प्रथमं मंगलाचरणं करोतु संस्कृत ब्रह्मांडम। जी। हाँ धेयं सदा परिभव नमभीष्टदोहं तीर्थास्पदं शिव विरिञ्चिनुतं शरण्यं भृत्यार्तिहं प्रणतपालभवाब्धिपोतं वन्दे महापुरुषते चरणारविन्दम् वन्दे विदेहतनयापदपुण्डरीकम् कैशोरसौरभसमाहृतयोगिचित्तम् हन्तुं त्रितापमनिशं मुनिहंससेव्यम् तन्मानशालिपरिपीतपरागपुञ्जम्। अस्तु, धन्यवादः। आचार्याः साक्षात् निवेद्यन्ते। अद्यतनपाठस्य प्रारम्भं कृत्वा अस्मान् अनुगृह्णन्तु आचार्याः। वागर्थाविव संपृक्तो वागर्थप्रतिपत्तये जगतः पितरो वन्दे पार्वती परमेश्वरौ। इदानीं महान्तः वैयाकरणः दृश्यन्ते। ते मन्ये अगर्तलायां तैः सह मदीयः वासः आसीत् भोजनकाले, स्पर्धाकाले एवं च अन्यस्मिन् कालेपि तेषां सान्निध्यम् आसीत्। अतः ते मया अभिवाद्यन्ते, नाम तु न स्मरन्, परञ्च ते सपरिवारः अगर्तलायाम् अस्माभिः सह वासं कृतवन्तः आसन्, अतः तान् अहम् अभिवादये। यथा च संयोजकमहोदयैरुक्तं यत् अद्यैव प्रकरणं समापनीयम् अस्ति, तथैव अहं व्यवहरिष्यामि यत् प्रकरणान्तं यावत् अद्यतनीयः पाठः गच्छेदिति। यथा च ह्यस्तने दिवसे मया उक्तं यत् अष्टसु स्थलेषु क्रियायाम् अन्वयः आवश्यकः भवति, तत्रैव कारिकाद्वयम् एकत्रैव आसीत्। सम्बोधनान्तं कृत्वोर्था कारकं प्रथमो वतिः धातुसम्बन्धाधिकारनिष्पन्नम् असमस्तन तथा यश्च भावेन षष्ठी चेत्युदितन्द्वयं साधुत्वमष्टकस्यास्य क्रियैवावधार्यताम् इति कारिकाद्वयम् एकत्रैवासीत्। तस्यैव व्याख्यानं तत्र प्रचलद् आसीत्। तद्व्याख्यानमेव अनुसरन् अहम् अग्रे चलाम्। यथा च मूले लिखितम् अस्ति तस्याः कारिकायाः अधः एव सम्बोधनान्तस्य क्रियायाम् अन्वयः, अर्थात् सम्बोधनान्तं यत् पदं भवति तस्य क्रियायाम् अन्वयः भवति। यदि वाक्ये साक्षात् क्रियापदं न भवति चेत् तथापि अध्याहृता क्रिया भवति, तस्याम् अध्याहृतायां क्रियायां तस्य सम्बोधनान्तस्य पदस्य अन्वयः भवति इति एकम् आसीत्। त्वं ब्रूहि देवदत्त इत्यादौ निघातानुरोधात् कथं सम्बोधनान्तस्य पदस्य क्रियायाम् अन्वयः, तत्र प्रमाणं दीयते। यदि सम्बोधनान्तस्य पदस्य क्रियायाम् अन्वयः न स्यात् तदा यः निघातः क्रियते स निघातः भवितुं नार्हति क्रियायाम् अन्वयं विना। अतः क्रियायाम् अन्वयः भवेत्, सा च क्रिया अध्याहृता वा स्यात्, यतोहि साक्षात् सम्बोधनस्य क्रियायां तु अन्वयः भवत्येव नहि। यदि साक्षात् सम्बोधनस्यापि क्रियायाम् अन्वयः स्यात् तदा सम्बोधनस्यापि कारकत्वं स्यात्। तदा अस्माभिर्यत् स्वीक्रियते यत् कारकं षड्विधं कर्ता कर्म च करणं च सम्प्रदानं तथैव च अपादानादिकरणं च इत्याहु कारकानि षट्, तत्र षड्विधत्वं यत् सर्वशास्त्रसिद्धं वर्तते तत् सिद्धान्तः कदाचित् अपक्षीयेत, तदर्थं साक्षात् क्रियायां तु अन्वयः न भवति अपितु अध्याहृतक्रियायां परम्परया अन्वयो भवति, तेन तत्र निघातस्वरो भवति। तत्रैव चलन् आसीत्, तत्रैव लिखितमस्ति समानवाक्ये निघातयुष्मदादेशाः
इत्यनेन समान वाक्ये एव तन्यमात्। भाष्यकारस्य एतद् वचनम् अस्ति। भाष्यकार ब्रूते समान वाक्ये, समान वाक्ये नाम एक वाक्ये, समान शब्दस्य केवलः एकः, सम इति पर्यायत्वेन स्वीक्रियते, अतएव समान वाक्ये नाम एक वाक्ये। निघात युष्मदादेशाः, युष्मदास अस्मदाद निघाताः ये भवन्ति। युष्मदस्मदादेशाः, युष्मद स्थाने अस्मद स्थाने ये आदेशाः, ते मे त्वां वाम वह नः, एते ये आदेशाः भवन्ति, ते पि निघाताः भवन्ति। भाष्यकारस्य एतद् वचनम् अस्ति। इतनेन समान वाक्ये एव तन्यमात्, तो समान वाक्य नाम एक वाक्य एव, तो यदि वाक्य क्रियाद्वयम् स्यात् तदा कदाचित् एकं वाक्यम् इति वाक्यस्य यल्लक्षणं वार्तिककारे उक्तं तस्य लक्षणस्य तत्र हानि स्यात्। अतः यदि क्रियाद्वयम् अपेक्षते चेत् तदा वाक्यद्वयं स्यात्, एक वाक्यद्वय सति एक समान वाक्यत्वं न स्यात्। तदा तत्र कः उपायः अस्माभिः अनुसर्तव्यः, तद् विषये एव कार्य वाक्यपदीयस्य कारिका अपि कारिकामपि उपस्थापयति कौण्डभट्टः। सम्बोधनपदं यच्च तत् क्रियायां विशेषणं प्रजानिदेव दत्तेति निघातोऽत्र तथा सति। सम्बोधनान्तं पदं यत्, अर्थात् यत् सम्बोधनान्तं किमपि पदं भवति, देवदत्त, यज्ञदत्त, चैत्र, गङ्गे, यमुने प्रभृतयः ये शब्दाः सन्ति, अर्थात् सम्बोधनान्तानि यावन्ति पदानि भवन्ति तत् क्रियायां विशेषणं, तानि सर्वाण्यपि पदानि क्रियायां विशेषणीभूतान्येव भवन्ति। ब्रजानि देवदत्त निघातु अत्र तथा सति, यदि क्रियायां सम्बोधनान्तस्य पदस्य अन्वयः न स्वीक्रियेत तदा देवदत्त इति सम्बोधनान्तं यत् पदं वर्तते तस्य निघातः न स्यात्। निघातो नाम सर्वावयवस्वरः इति वैयाकरणनिकाये वर्तते। तदा अत्र क्रियायाम् अन्वयः आवश्यकः अस्ति सम्बोधनान्तस्य पदस्य निघातस्वीकारे इति कारिकायाः अक्षरार्थः। तस्यैव व्याख्यानं श्रीमता कौण्डभट्टेन वैयाकरणभूषणसारस्य मूले एवं करोति। पचति भवति देवदत्तः इत्यादौ तु सूत्रभाष्यादिरीत्या एकवाक्यता असत्वात् स्यादेव, एकवाक्यता सत्वात् स्यादेव निघातः। पचति भवति अस्ति, पचति भवति देवदत्तः, अत्र पचति भवति इति क्रियाद्वयम् अस्ति। यदि एकतिङ् वाक्यम् इति अस्माभिः स्वीक्रियते तदा अत्र एकाधिक तिङन्तं पदं वाक्ये तत्र प्रयुक्तं वर्तते तदा एकवाक्यता न स्यात्। परञ्च स्वयं भाष्यकारेण एतादृशेषु स्थलेषु एकवाक्यता अङ्गीकृता अस्ति, अतः यदि क्रियाद्वयम् अपि भवति चेत् तदा एकवाक्यत्वस्य हानिर्न भवति। पचति भवति देवदत्त इत्यादौ तु सूत्रभाष्यादिरीत्या एकवाक्यता सत्वात्, सूत्रकारैरपि एकवाक्यत्वम् अङ्गीकृतं तिङन्तद्वयस्थले, एकस्मिन् वाक्ये तिङन्तद्वयं यदि स्यात् तथापि एकवाक्यताया हानिर्न भवति। भाष्यकारैरपि पश्चिमृगु धावतीति तत्र उदाहरणत्वेन प्रदिष्टं, तेन तिङन्तद्वय सत्यपि एकत्व समानवाक्यत्वं भवत्येव तेन निघातः। अत्र निघातविषये चर्चा क्रियते। अत्र निघातः आमन्त्रितस्य इति सूत्रेण क्रियते। आमन्त्रितस्य इति आमन्त्रितस्य च इति सूत्रद्वयं वर्तते। एकं हि सूत्रं षष्ठाध्याये उपात्तं वर्तते, अन्यद् हि सूत्रम् अष्टाध्याये अष्टमाध्याये उपात्तं वर्तते। यत् हि सूत्रं षष्ठाध्याये वर्तते तत् आद्युदात्तं कुरुते, परञ्च यदि अष्टमाध्याये सूत्रम् आमन्त्रितस्य च वर्तते तेन सूत्रेण तत्र निघातः क्रियते। निघातः क्रियते नाम तत्र सर्वोऽपि स्वरः निघातः भवति इति अभिप्रायः अस्ति। तत्
आमन्त्रितस्य इति सूत्र यद् वर्तते तस्य तत्र पदात् परस्य पदात् इत्यस्य अनुवृत्तिः जायते तेन पदात् परः तिङ अतिङ इत्यपि एकं सूत्रं वर्तते तत्रापि पदात् परः इत्यस्य अनुवृत्तिर्जायते तेन तिङन्तात् तिङ अतिङः अतिङन्तात् परो अतिङः अत्र पञ्चमी अस्ति तिङ् इति प्रत्यय अतः तत्र तदन्त परिभाषया तदन्तस्य उपस्थिति तेन अतिङन्तात् परः यत् तिङ् तन्निहन्यते इति तस्य अर्थः परञ्च अत्र आमन्त्रितस्य इति सूत्रेण निघातः क्रियते तदा जानीहि इति तत्र ब्रजानि देवदत्त त्वं जानीहि इति जानीहि क्रियायाः अध्याहारः क्रियते क्रिया सह सम्बोधनान्तस्य पदस्य यदा अनुवृत्तिर्जायते तदा एव देवदत्त इत्यस्य निघातः भवति एतदेव एतदपि निघातकरणे क्रियायाम् अन्वयः यावन् न स्यात् तावत् निघातः न स्यात् एतदपि भाष्यकारेण स्वीकृतम् अतः सम्बोधनान्तस्यापि पदस्य क्रियायाम् अन्वयः अस्माभिः रङ्गीकर्तव्यः तदेव लिखितम् अस्ति तिङतिङ इति सूत्रयता तिङन्तानामपि एकवाक्यता स्वीकारात् भाष्यकारेण उक्तं तिङतिङः तेन पचति भवति इत्यत्र भवति पदे पदस्य निघातो न भवति यतोहि पचति भवति इत्यत्र यद् हि भवति पदं तत् तिङन्तादुत्तरं पदमस्ति परञ्च तिङतिङः इति सूत्रेण अतिङन्तात् परं यत् वर्तते तस्यैव क्रियते निघातः त पचति भवति इत्यत्र तु पचत् इति तिङन्तं पदं तस्मात् तिङन्ताद् उत्तरस्य भवति इत्यस्य तत्र निघातो न भवति इति तत्र अतिग इति तत्र यः निषेधः कृतः अस्ति तिङ् भिन्न इति कृतः अस्ति एतेन ज्ञायते यद् वाक्ये तिङन्तद्वयं भवति तत्र निघातो न स्यात् तदर्थं तत्र अतिङ इति कृतः अस्ति तेन सिद्धं भवति यद् वाक्ये तिङन्तद्वयं भवति अतिङन्तद्वय सत्यपि एकवाक्यता भवत्येव भासूत्रकारेणापि तत्र तिङतिङः इत्यत्र यद् व्यावर्तनं कृतं यत् तिङन्तात् अतिङन्तात् भिन्नस्य भिन्नन्तात् पदात् उत्तरस्य भवति निघातः तेन पचति भवति इत्यत्र भवति इत्यस्य निघातो न भवति इति सूत्रकारस्य एतत् सूत्रबलेनापि अस्माभिः ज्ञायते यत् तिङन्तानामपि एकवाक्यत्वं भवत्येव तिङन्तद्वयमपि भवति तदा एकवाक्यम् एकवाक्यत्वं भवत्येव किञ्च वाक्यस्य अन्यजल्लक्षणं वर्तते सुप्तिङन्तचयो वाक्यं क्रियावाकारकान्विता एतदपि यद्वाक्यं वर्तते तत्रापि सुप्च तिङ्च इति सुप्तिङौ अतयोः चयः समूहः तद्वाक्यं तेन सुबन्तानां समूहः अपि वाक्यं यथा त्वया गन्तव्यं मया एधनीयम् इति सुबन्तानां समूहः त्वया ग्रामो गन्तव्यः इति सुबन्तानां समूहः अप्तिङन्तानामपि समूहः तत्र पचति भवति इति एतेन सुबन्तानामपि समूहः वाक्यमुच्यते तिङन्तानामपि वाक्यमुच्यते एवं च सुप्तिङन्त एतयोर्द्वयोः समूहः अपि वाक्यमुच्यते देवदत्तः ग्रामं गच्छति अत्र सुबन्तम् अपि वर्तते तिङन्तम् अपि वर्तते अत् इत्थञ्च त्रिविधं वाक्यम् अस्माभिः दृश्यते सुबन्तानां समूहः एकविधं तिङन्तानां समूहः द्वितीयम् एवं च सुप्तिङन्तयोः समूहः तृतीयम् अथवा क्रिया वा कारकान्विता अर्थात् कारकेन यदि अन्विता क्रिया स्यात् तदा तदपि वाक्यं भवति वाक्यलक्षणं यत्र विधं कृतम् अस्ति तत्रापि तिङन्तद्वयस्य वाक्यत्वम् अस्माभिरङ्गीक्रियते एव
अतः समान वाक्ये हानिर्नास्ति तिगंत द्वय पद सत्वेपि। अस्तु एकतिंग वाक्यम इति वदताम वार्तिककाराणां मते परम न, परंतु कश्चित् ब्रूते अयि भो एतत् अस्ति अमरकोशादि वाक्यम आश्रित्य भवता तिगंत द्वय समूहस्य स्यापि वाक्यत्वं साधितम्, तत्र क्लेशः नास्ति। परंच यह वार्तिककार स्वयं वदति एकतिंग वाक्यम वार्तिककार मतेन यस्मिन् वाक्ये एकाधिकं तिङन्तं पदं स्यात् तस्य तु वाक्यत्वं एक वाक्यत्वं नाङ्गीक्रियेत, अतः वार्तिककार मतेन तत्र समान वाक्यत्वं क्षीयते अपहीयते वा इति किञ्चित् शनैः स्वीकरोति, अन्ते च पुनर्व्याख्याति तत्रापि भवितुम् अर्हति। श्रूयतां कथमिति, तत्रैव समाधानं दत्तम् अस्ति। वस्तुतस्तु एकतिङ् विशेष्यकं वाक्यं, तत्रापि समाधानं दत्तं। यदि एकतिङ् विशेष्यकं अर्थात एकं तिङन्तं पदं विशेष्यं यत्र, तेन यदि द्वितीयं तिङन्तं पदं विशेषणीभूतं स्यात् तदा हानिर्नास्ति। यदि एतादृक् व्याख्यानम् अस्माभिः क्रियते तदा तिङन्तद्वय सत्यपि एक समान वाक्यत्वे हानिं नास्ति। मया ह्यस्तने दिवसे प्रयुक्तं यद् लघु शब्देन्दुशेखरेपि नागेशभट्टेन इत्थं व्याख्यातम् एकतिङार्थ मुख्य विशेष्यकत्वं, तेन तिङन्तद्वय स्थले एकस्य विशेष्यतम विशेष्यता भवति अपरस्य च प्रकारता भवति, यथा पचति भवति इत्यादौ भवति इत्यस्य विशेष्यत्वं भवति एवं च पचत इत्यस्य तत्र विशेषणत्वं भवति, यतो हि पचत इत्यत्र पाककर्ता इत्यर्थः। यदि कर्ता इत्यर्थः क्रियते तदा तस्य कर्तुः तिङन्त व्यापारस्य विशेषणत्वं अस्माभिः अङ्गीक्रियते। तिङर्थस्तु विशेषणं, तिङः ये अर्थाः भवन्ति कर्तिकर्मसङ्ख्याकाला ते सर्वेपि विशेषणीभूताः एव भवन्ति। अतः यदि पचति भवत्यत्र पचति इति तिङन्तपदस्य कर्ता अर्थः स्वीक्रियते तद् विशेषणीभूतं भवति, तदपेक्षया भवति क्रियाया विशेष्यत्वं भवति, तदा एकतिङ्विशेष्यकं वाक्यम् इति बोधने हानिर्नास्ति। अवगम्यते न वा? अवगम्यते, अवगम्यते। क्लेशः नास्ति, यतो हि अद्य समयः न्यूनः अस्ति, अत एव वेगेन वच्मि। अस्तु, तदेव लिखितमस्ति एकतिङ् विशेष्यकं वाक्यम् इति तदभिप्रायस्य एलाराजीयादौ वैयाकरणभूषणे अस्माभिः प्रतिपादितत्वात्, तत्र एलाराजस्य यद्व्याख्यानं वर्तते तेनापि तथा अङ्गीकृतम्। मयापि वैयाकरणभूसंसारे कौण्डभट्टः स्वयं वदति मयापि वैयाकरणम् अस्माभिरपि तत्र प्रतिपादितत्वात् तथा प्रतिपादितं वर्तते, तन्मतेपि भवत्येव तेषां मतेपि भवत्येव वार्तिककार मतेनापि कदाचित् भवत्येव व्याख्यानं यद्येवं क्रियेत चेत्, अतः पचत् भवतीत्यत्र तिङन्तद्वयस्थले समानवाक्यत्वस्य हानिर्नास्ति एव इति सर्वेषाम् एतद् मतम् अस्ति। अग्रे वदन्ति कृत्वोर्था, तत्र द्वितीयम् अस्ति यत् यत् कृत्वसुच् अर्थ यावन्तः प्रत्ययाः भवन्ति तेषां प्रत्ययानामपि क्रियायामेव अन्वयो भवति इति द्वितीयम् अस्ति। अष्टविदेषु इदानीं द्वितीयम् अस्ति, तद्वदति सङ्ख्याया क्रियाभ्या वृत्तिगणने कृत्वसुच् इति सूत्रम् अस्ति, तत्र क्रियाया क्षम्यतां सङ्ख्याया क्रियाभ्या वृत्तिगणने, अत्र तत्र क्रियाभ्या वृत्तिगमने तत्र अर्थः क्रियते जनने उत्पत्तौ, यदा एकस्याः सङ्ख्यायाः संख्यावाचिकाः ये शब्दाः भवन्ति अत्र पञ्चम्याम् अस्ति तेभ्यः शब्देभ्यः कृत्वसुच् प्रत्ययः क्रियते। यदि क्रियायाः उत्पत्तेर्गणना क्रियते, यदि क्रियायाः उत्पत्तेर्गणना क्रियते तदा
तद अर्थद्वित्वे तत्र संख्यावाचक शब्देभ्यः तत्र कृत्वसुच प्रत्यय भवति तत्र इति क्रियायोगे तत्साधुत्वोक्ते अनेन सूत्रेणापि क्रियायाः योगे एव संख्या शब्दात् कृत्वसुच प्रत्यय भवति अतएव तत्र उक्तं कृत्वसुच प्रत्ययाः ये सन्ति न केवल कृत्वसुच प्रत्यय एतदर्थकाः अन्येऽपि प्रत्यया यदि स्यात् सुजादया तदा तस्यापि क्रियायामेव अन्वयो भवति यतोहि तस्माद् अनन्तरं सूत्रम् अस्ति द्वि त्रि चतुर्भ्यः सुच द्वि त्रि चतुःशब्देभ्यः सुच प्रत्ययो भवति वदति अयि भो द्वि त्रि चतुःशब्देभ्यः भवद्भिरुक्तः परञ्च संख्या शब्दः प्रथमः एकः अस्ति एक शब्देभ्यो नोक्तं तदा वदति एकस्य सकृच्य एक शब्दस्य शब्दात् तु तत्र सुच प्रत्ययः स्यात् परञ्च एक शब्दस्य स्थाने सकृत् आदेशोऽपि भवति तेन तत्र भवति ए सकृत् भुङ्क्ते परन्तु एतद् ध्यातव्यम् एक इत्यत्र अभ्यास इत्यस्य क्रियाभ्यास इत्यस्य योगः नास्ति तत्र आवृत्तिर्न भवति अतः द्वि त्रि द्विकृत्य भुङ्क्ते त्रिकृत्य भुङ्क्ते एतत्तु भवत् चतुर्कृत्व भुङ्क्ते इति भक्तुमहति अतेव दुर्वचनेचि आचार्यस्य सूत्रं वर्तते दुर्वचनेचि अत्रापि द्विसंख्या शब्दात् सुच् प्रत्ययः कृतः अस्ति अत एव दुर्वचनेचि इति प्रयुज्यते तदा सुच् पञ्चशब्दात्तु अर्थात् पञ्चमशब्दात्तु कृत्वसुच् प्रत्ययो भवत्येव तदेव एकैकस्य उदाहरणं प्रदत्तम् आसीत् ह्यस्तने दिवसे मया प्रत्येकस्य उदाहरणं प्रोक्तम् आसीत् क्रिया तत् लिखितम् अस्ति क्रियाया अभ्यावृत्ति पुनर्पुनर्जन्म स्वयं लिखति अभ्यावृत्ति इत्यस्य अर्थः अस्ति पुनर्पुनर्जन्म पुनः पुनः सा क्रिया क्रियते अर्थात् भोजनं यद् भवति एकस्मिन् आनि पञ्च कृत्वो भोजते एकदा भुक्त्वा पुनर्भुङ्क्ते पृच्छति च वैद्य चिकित्सकेन उक्तं होराद्वयानन्तरं नूनं भोक्तव्यं यदि डायबिटीज रोगस्य आरोगी अस्ति चेत् तद्विकृत्वा भुङ्क्ते त्रिकृत्वा भुङ्क्ते पञ्चकृत्वा भुङ्क्ते अतएव तत्र क्रियाया अभ्यावृत्ति इत्यस्य अर्थः अस्ति पुनर्पुनर्जन्म पुनः पुनर्जन्म तस्मिन् द्योत्ये इत्यर्थात् एतादृशः अर्थः यदि द्योत्यः स्यात् तदा संख्यावाचकशब्दात् सुच् प्रत्ययः कृत्वसुच् प्रत्ययो वा भवति एतेनापि सिद्धान्तितं यत् क्रियाया योगे एव कृत्वोर्थाः प्रत्ययाः भवन्ति तृतीयम् आगतं कारकं कारके इत्यदि कृत्य तेषां व्युत्पादनात् वदति अयि भो कारकं भवता उच्यते परञ्च कारकमिति तु सूत्रं न मया दृष्टं मया तु कारके इति सूत्रं दृष्टं कारके इत्यधिकृत्य अत्वया उच्यते कारकं वदति अयुवो चिन्ता मास्तु कारके इति यत् सप्तम्यन्तं पदम् अस्ति तत् प्रथमार्थे एव अस्ति अतः सूत्रे कारके अस्ति परञ्च अर्थविवेचनकाले कारकं गेयम् तस्यैव कारके इति पदस्य कारकान्तरेषु पञ्चम्यादिषु अनुवृत्तिर्जायते अतः अर्थः भवति कारकं सत् अपादानं कारकं सत् सम्प्रदानं कारकं सत् करणं कारकं सत् अधिकरणम् इति एकः अर्थः पुनः वदति अयि भो एतन् मतं भवताम् अस्ति उत ग्रन्थकाराणां तदा उच्यते शृणु भाष्यकारः द्विधा अत्र विवरणं करोत् भाष्यकारः वदति यत् कारके इत्यत्र कारकशब्दः क्रियापरः कारक इति क्रियापरः शब्दः अस्ति तदुत्तरवर्ती सप्तमी विभक्ति विषये अस्ति
तेन अर्था भवति क्रिया विषये। असैव पदस्य अन्यत्र कारकेषु अनुवर्तिर् जायते तेन अर्था भवति क्रिया विषये। तत्र यद्ध्रुवं तद् अपादानम्। अतः समाधानं भाष्यकारेण द्विधा कृतम् अस्ति। श्रूयतां लिखितमस्ति कारके इत्यधिकृत्य तेषां व्युत्पादनात्। कारके इति सूत्रं गृहीत्वा तस्य व्युत्पत्ति भाष्यकारेण प्रदर्शिता वर्तते। कारक शब्दो हि क्रियापरः, स्वयं लिखति कारक शब्दो हि क्रियापरः। करोति कर्तृकर्मादि व्यपदेशादिति व्युत्पत्ते, तत्र स्वयं व्युत्पत्तिर्लब्धा अस्ति। तकारकम् इति भवति, तकारकम् इत्यत्र णवुल् प्रत्यक्रिय धातो क्रियते तदा कारकम्, यदि तिच् प्रत्यक्रियते तदा कर्ता। कदाचित् छात्रः पृच्छति हिन्दीभाषायां, गुरो कर्ता कः भवति, हिन्दीभाषायां पृच्छति कर्ता कः उच्यते, तदा हिन्दीभाषायाम् उत्तरं ददाम, जो कर्ता है वो कर्ता है। करोतीति कारकम्, यः कश्चित् किमपि कार्यं कुरुते स एव कर्ता उच्यते, तो जो कर्ता है वो कर्ता है। अतएव कर्ता शब्दः तथैव विभिर्यते, भाष्यकारेणापि उक्तं करोतीति कारकम्। करोतीति कारकम् इत्यस्य अर्थः अस्ति क्रियाजनकं कारकम्, क्रियान्वयी कारकम् इति। तदेव लिखितम् अस्ति तथा च अग्रिमेष्वपि अपादानादि संज्ञाविधिषु क्रियार्थक कारक शब्दानुवृत्त्या क्रियान्वयित्वमेव संज्ञा इति भासे स्पष्टम्। तदा क्रियापरकस्य कारकपदस्य कारकान्तरेषु अनुवृत्तिर्जायते, अतः तत्र कारकान्तरेष्वपि अयमेव अर्थः भवति तेन क्रियान्वयित्वमेव संज्ञा इति। तदा तदेव लिखितं यत् कारकं यदि उच्यते चेत् तदा क्रिया सा तस्य सम्बन्धः आवश्यकः अस्ति। अतः क्रियान्वयित्वं कारकत्वं क्रियाजनकत्वं कारकत्वम् अस्माभिः स्वीक्रियते। तेन सम्बन्धादीनां क्रियायाम् अन्वयाभावात् अस्माभिः तस्य कारकत्वं नाङ्गीक्रियते इति। तदेव लिखितम् अस्ति संज्ञा इति। इत्थञ्च कारकस्यापि क्रियायाम् अन्वयः भवत्येव। पुनः अस्ति कारिकायां तत्रैव प्रथमो वतिः, वदति वतिप्रत्ययविधायकं सूत्रद्वयम् अस्ति। एकं सूत्रम् अस्ति तेन तुल्यं क्रिया चेद् वतिः, अद्वितीयम् अस्ति तस्य द्वितीयम् अस्ति तस्य इव तदा तस्य इव अस्ति वा किं तत्र तस्यैव तत्र तस्यैव तत्र तस्यैव तत्र हा हा अस्तु तत्र एतयोर्द्वयोः सूत्रयोर्मध्ये प्रथमं सूत्रम् अस्ति तेन तुल्यं क्रिया चेद्वति अस्ति, अतएव प्रथमो बतिः इति उक्तम् अस्ति सूत्रद्वये। प्रथमं बतिविधायकं यत् सूत्रम् अस्ति तत्र तस्यापि क्रियायामेव अन्वयो भवति। ब्राह्मण बत् अधीते, अत्र तेन तुल्यं, तेन इति तृतीयास्ति करणम् अस्ति, अतः तत्र करणकारकं यद्भवति तस्मात् करणकारकात् तत्र बतिप्रत्ययो भवति यदि क्रियायां तुल्यता स्यात्, क्रियातुल्या स्यात्। ब्राह्मणवत् अधीते, कश्चित् क्षत्रियः अस्ति परञ्च दृश्यते असौ क्षत्रियः सन्नपि प्रातःकाले उत्थाय गुरुं प्रणम्य गुरो सकाशात् ब्रह्मञ्जलिमुद्रया उपविश्य यथा गुरुरध्यापयति तथा तस्मात् गुरो स अधीते। तदा स दूरात् पश्यति वदति ब्राह्मणवत् अधीते। यथा ब्राह्मणाः अध्ययनं कुर्वन्ति विधिपूर्वकं गुरो सकाशात् आख्यातोपयोगे इति सूत्रम् अस्माभिः कारकप्रकरणे बहुधा अधीतमेव,
तथैव यदि कश्चित् क्षत्रियोपि तथैव अध्ययनं करोति तदा तत्र ब्राह्मणवत् अधीते इति प्रयोगः भवति। तदा तत्रैव उच्यते क्रियया यदि अन्वय क्रियायां यदि अन्वयः न स्यात् क्रियया सह सम्बन्धः न स्यात् तदा वति प्रत्ययः भवितुं नार्हति। तदेव लिखितम् अस्ति क्रियया इति कथम् उच्यते पुत्रेण सदृश स्थूलः यथा पुत्र स्थूलः तथा पिता स्थूलः। अत्र गुणे मा भूत् मूले लिखितम् अस्ति गुणे मा भूत् गुणस्य यदि तुल्यता अस्ति चेत् तदा तत्र वति प्रत्ययो न भवति क्रियायां तुल्यता भवेदिति। तत्र अस्माभिः दृष्टं यत् यत् वति प्रत्ययः यत्र क्रियते तत्रापि क्रियायाम् अन्वयः आवश्यकः इति तत्रैव लिखितम् अस्ति। मूले चलाम तेन तुल्यं क्रिया चेद्वतिः इति विहितः। तत्र यत् तुल्यं सा क्रिया चेत् तद्ब्राह्मणे ब्राह्मणे यथा क्रियाया तुल्यता वर्तते अध्ययनक्रियाया तुल्यता वर्तते तथैव यदि ब्राह्मणे तरे क्षत्रियादौ अध्ययनक्रियाया तुल्यता स्यात् तदा तृतीयान्तेन पदेन वति प्रत्यय क्रियते ब्राह्मणेन इति आसीत् तद् ब्राह्मणवत् इति ब्राह्मणेन तुल्यः ब्राह्मणेन सदृशः। एतदपि ध्यातव्यं तुल्यार्थवाचकाः ये शब्दाः भवन्ति तेषां योगे तृतीयापि भवति षष्ठ्यापि भवति तुल्यार्थैरतुलोपमाभ्यां तृतीयान्यतरस्याम्। अतः ब्राह्मणेन तुल्यः रामस्य तुल्य सदृशः इत्यपि भवति। अत्र तृतीयान्तं यदि पदं स्यात् यतोहि सूत्रे तेन लिखितम् अस्ति अतः तृतीयान्तेन पदेन तत्र वति प्रत्ययो भवति। तदेव लिखितम् अस्ति तत्र यत् तुल्यं सा क्रिया चेत् यदि क्रियायाः तुल्यता स्यात् तदा तत्तृतीयान्तेन पदेन वति प्रत्यय क्रियते इति। अग्रे वदति धातु सम्बन्धाधिकारे धातु सम्बन्धाधिकारे तद्धातुना सह यस्य सम्बन्धः भवति ते प्रत्ययाः अर्थात् येषां प्रत्ययानां धातुना सह सम्बन्धः दृश्यते तेन तत्र तृतीयाध्यायस्य ये प्रत्ययाः सन्ति तेषां सम्बन्धः धातुना सह भवति अतः तेषामपि क्रियायाम् अन्वयः भवति। तदेव लिखितं धातुसम्बन्धे प्रत्यया सूत्रमस्ति धातुसम्बन्धे प्रत्यया धातुसम्बन्धे प्रत्ययाः भवन्ति शत्रिसा नच कानच पशु एते ये प्रत्ययाः भवन्ति ते धातो इति अधिकृत्य एव आगताः भवन्ति अतः धातुभिः सह एतेषाम् अन्वयः आवश्यकः अस्ति। तदेव तत्र लिखितम् इत्यधिकृत्य तेषां विधानात् उदाहरणं मया ह्यस्तने दिवसे दत्तमासीत् यथा वसन्ददर्श वसन्ददर्श इत्यत्र दृशिक्रियायाम् अन्वयः भवति तदा वसन् इति प्रयोगः यद्यपि वसन् इति प्रयोगः क्षत्रिप्रत्ययः अस्ति परञ्च सत्रिप्रत्ययस्य प्रयोगस्तु लटसत्रसानचाव प्रथमासमानादिकरणे लटस्थाने एव भवति लट्लकारस्य प्रयोगस्तु वर्तमाने काले अर्थे भवति परञ्च अत्र वर्तमाने काले नास्ति अत्र भूते अर्थे अस्ति। वदति अयि भो पाणिनिना आचार्येण तु उक्तं यत् लटस्थाने सत्रसानचो स्यातां भवता उच्यते भूते अर्थे अपि भवति। तदा वदति अयि भो पाणिनेरेव प्रामाण्यम् अस्ति वर्तमानसामीप्ये वर्तमानवद्वा वर्तमानस्य सामीप्ये यदि भूतं भविष्यत् वा भवेत् तदा तथा प्रत्ययः कर्तुं शक्यन्ते अतः भूते अर्थेऽपि तत्र क्षत्रिप्रत्ययः विहितः अस्ति उषित्वा ददर्श इति अर्थः भवति तेन तत्र भूतकाले अर्थे अर्थः अस्ति वसन्ददर्श इति टीकायां क्वचित् प्रयोगः भवेदिति। पुनः अस्ति असमस्तनय असमस्तनय वदति यस्य नय इति अव्ययस्य समासः न केनापि भवेत् एतादृशो यो हि नय भवति तस्य नयः अपि क्रियायामेव अन्वयो भवति। तदा वदति अयि भो नय कतिविधः भवति यत्
कदाचित क्रियायाम अन्वयो भवति, कदाचित क्रियायाम अन्वयो न भवति। वदति नयस्य अर्थः प्रष्टव्यः त्वया, नयस्य अर्थः मुख्यतया भवति पर्युदासः अप्रत्यय प्रच्छेदश्च, नयर्थो द्वौ समाख्यातौ पर्युदास प्रसह्यकौ इति। नयः इति अव्ययः, नय इति अव्ययस्य अर्थद्वयं भवति पर्युदासः अप्रसह्य प्रच्छेदः। पर्युदासार्थकं यन्नय अव्ययम् तस्य तु सुबन्तेन सह कारकेन सह समासः भवति। यथा अब्राह्मणम् आनय, ब्राह्मण यद् अस्ति कारकं ब्राह्मणं तेन सह नय अन्वयो भवति। नय इति सूत्रेण, नय इति समर्थेन समस्यते इति सूत्रं नय अस्ति। अतः एतादृश नय विषये मया नोच्यते। यस्य नयः न समासः भवति केनापि, अर्थात् समासायोग्यं, समासस्य योग्यं यन्नय नास्ति तस्य क्रियायाम् एव अन्वयः। साक्षात् नोक्त्वा प्रसह्य पर्युदास विषये को यो नय तस्य क्रियायामेव अन्वयो भवति। तदेव लिखितम् अस्ति, प्रसह्य यस्य नय समासः न भवति स नय अत्र ज्ञातव्यः। नयौ समाख्यातौ पर्युदास प्रसह्यकौ पर्युदास सदृशग्राही, प्रसह्यस्तु निषेधकृत। पर्युदास यः भवति सदृशग्राही भवति, नैव युक्तम् अन्य सदृशाध्यधिकरणे तथा ह्यर्थगति परिभाषा अपि वर्तते। अतः ब्राह्मण भिन्न ब्राह्मण सदृश अर्थ गृह्यते। परञ्च यः प्रसह्य प्रच्छेदः भवति तस्य तु सर्वथा तत्र अत्यन्ताभाव अन्योन्याभावो एव अर्थ गृह्यते। अभावः चतुर्विधः इति स्वीक्रियते, प्रागभावः प्रध्वंसाभावः अत्यन्ताभावः अन्योन्याभावः। तत्र यत्र प्रसह्य प्रच्छेदकः अर्थः अस्ति तत्र अन्योन्याभावः अर्थः अत्यन्ताभावो वा अर्थः इति मञ्जूषादिग्रन्थेषु अस्ति। इदानीं विस्तरेण तच्चर्चा न क्रियते, यतोहि प्रकरणं समापनीयम् अस्ति। पर्युदासस्य क्रिया सह अन्वयो भवति, अत एव लिखितं क्षम्यतां प्रसह्य प्रच्छेदस्य क्रिया सह अन्वयो भवति। तदेव लिखितम् अस्ति, प्रसह्यस्तु विज्ञेयः क्रिया सह यत्र न, यत्र क्रिया सह न भवति। प्रसह्य प्रच्छेदार्थकः यो हि न भवति तस्य तु क्रियायाम् एव अन्वयो भवति। अतेव तत्र कारिकायां लिखितम् आसीत् असमस्तनय इति। तदेव मूले वच्मि, समासायोग्यः समासेन योग्यः नास्ति, समासस्य योग्यो वा नास्ति, समासाय योग्यो वा नास्ति। अत्र अस्माभिः कर्तव्यः एवं प्रसह्य प्रतिषेधियो नय इत्यर्थः। साक्षादेव वदति प्रसह्य प्रच्छेदार्थको यो न स एव न अत्र ग्राह्यः। उत्तरपदार्थान्वयेऽपि समासविकल्पेन पक्षे असमस्तत्वात् यथायुक्तग्रहणायोगात्। वदति अयि भो एतत् तु अस्ति, परञ्च कदाचित् एवं भवति, नया सह समासः कदाचित् विकल्पेनापि भवति। यदा नया सह समासः न स्यात् तदा तदा वदति अयो, यदि भवता उच्यते विकल्पेन वा यदि समासस्य अभावः अस्ति चेत् तदा अभावस्तु अस्त्येव। अतः तत्र अभावरूपः अर्थः अस्माभिर्ज्ञातव्यः। तदेव लिखितं यत् उत्तरपदार्थान्वयेऽपि अर्थात् यदा नये समासः तत्पुरुषसमासः क्रियते, तत्पुरुषसमासेऽपि उत्तरपदार्थस्यैव प्राधान्यं भवति। अत एव यदि उत्तरपदार्थस्य प्राधान्यं न स्यात् तदा तत्पुरुषसमासः न स्यात्। अतः अब्राह्मण इत्यादौ तत्र ब्राह्मणपदार्थस्य एव प्राधान्यं भवति इति। तत्र उत्तरपदार्थान्वयेऽपि समासविकल्पेन, यदि समासः विकल्पेन भवति चेत् तत्पक्षे असमस्तत्वात्, तत्पक्षे समासाभावसमये तु समासः नास्ति। अतः
यथा श्रुत ग्रहायोगात तदा तु तत्र यथा श्रुत ग्रहायोगात यथा श्रूयते तथैव प्रयोग क्रियते समासस्य आवश्यकता एव तत्र न भवति। तस्यैव उदाहरणं दत्तमस्ति न च असमस्तनयः क्रियाया क्रियान्वये मानाभावः। कश्चित् वदति अयि भो यस्य नयः समासः न भवति तस्य क्रियायाम् अन्वयो न भवति। यस् क्रियायाम् अन्वयो न च असमस्तनयः असमस्तनयः अर्थात् यस्य नयः समासः न क्रियते तस्य क्रियान्वये तस्य क्रियायाम् अन्वयो भवति मानाभावः इति न। अर्थात् यस्य समासः न भवति तस्य क्रियायाम् अन्वयो न भवति इति न वक्तव्यम्। तदा उदाहरणमस्ति न त्वं पचसि अत्र नया सह समासः नास्ति तथापि नयर्थस्य पाकक्रियायामेव अन्वयः। एवं न युवां पचथः अत्र नय समस्तः नास्ति तथापि पचिक्रियायामेव अन्वयः। अतः एतद् आवश्यकं नास्ति यत् असमस्तो जो नय भवेत् तस्य क्रियायाम् अन्वयः न स्यात् क्रियया सह अन्वये नैव समासे नैव इति न। नास्ति इति क्रियते सकृद् अस्ति न गच्छति इति क्रियते सकृद् अस्ति तथापि क्रियायाम् अन्वयः भवत्येव समासः भवेत् न वा भवेत् यत् तस्य समस्तस्य तु समस्तं यद्भवति तत्तु पृथक् तस्य तु क्रियायाम् अन्वयः भवत्येव नैव। परन्तु यत् समस्तं न भवति तस्य तु क्रियायाम् अन्वयः भवत्येव। तदेव लिखितमस्ति न त्वं पचसि न युवां पचथः चैत्रो न पचति घटो न जायते इत्यादौ क्रियाया एव निषेध प्रतीते समासाभावेपि प्रतीते तत्र क्रियायाम् एव अन्वयः भवति तथैव प्रतीतिर्जायते क्रियाया एव निषेध क्रियते। अतः न त्वं पचसीति अर्थ इत्यस्य बोधः भवति पाकक्रियां त्वं नाचरसि अतः अत्रापि क्रियायामेव अन्वयः भवति इति प्रतीतिः भवति। प्रतीतिर्नाम अनुभवः त अनुभवस्तु लोकव्यवहारः त लोकव्यवहारस्य तु प्रामाण्यं सर्वातिशयी अस्माभिरङ्गी क्रियते अतः प्रतीते तथापि अन्वयः भवति। अत एव विद्यमानेपि घटे तादृशप्रयोगः विद्यमानेपि घटे तादृशप्रयोगः तथा च घटो नास्ति इति प्रयोगः अस्ति तन्नय इत्यस्य अस्तिक्रिया सह सम्बन्धः अस्ति तदा इत्यत्र अपि अस्तित्वाभाव एव बोध्यते। तन् अस्त्यर्थो यः सत्ता तस्य सत्तायाः अभावः बोध्यते। इत्थञ्च घटो नास्ति इत्यादि स्थलेषु नयः तु अस्तिक्रिया सह एव अन्वयः भवत्येव। अत एव मया उक्तं यत्र नयः समासो न भवति तत्र यो नय भवति तस्य क्रियायाम् एव अन्वयः भवति इति पूर्वम् अस्माभिः उक्तम्। तथा च भूतले न घटः वदति भूतले न घटः अत्र तु क्रिया नास्ति उच्यते क्रिया नास्ति परञ्च क्रिया अत्र त्वया तत्र अध्याहर्तव्या यतोहि अस्ति क्रियाया अन्ततः सर्वत्र स्वीक्रिय क्रियते। स्मरतु प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे इति सूत्रस्य व्याख्यानावसरेपि नागेशभट्टेन लघु शब्देन्दुशेखरे कृतं यत् प्रातिपदिकस्यापि कारकत्वमेव यतोहि अस्तिक्रियाया सर्वत्र अन्वयो भवति अन्ततः। अतः अत्रापि तथैव अस्ति न
नहि घटो न, हाँ उदाहरण जायते, हाँ भूतले न घटः, तार्थ अस्ति भूतले न घटः अस्ति, तत्रापि अस्ति क्रिया स एव नया अन्वयो वर्तते, इत्यत्रापि अस्ति इति अध्याहार्यम् मूले लिखितम् अस्ति, अत्रापि अस्ति क्रियाया अध्याहारः कर्तव्यः। प्रकारता सम्बन्धेन नयर्थ विषयक बोधे धातुजन्य भावरूपस्थितिर हेतुत्वस्य क्लिप्तत्वात्, इदानीं कार्यकार भावन भावन कार्यकारण भाव विषय उच्यते, प्रकारता सम्बन्धेन नयर्थ विशेषक बोधे, यत्र नयर्थस्य विशेषत्वेन बोधा क्रियते तत्रापि धातुजन्य भावनोपस्थितिर हेतुत्वम्, प्रकारता सम्बन्धेन नयर्थ विशेषक बोधे, प्रकारता सम्बन्धेन यत्र नयर्थस्य बोधः स्यात् तत्रापि नयर्थो तत्र विशेष्यः भवतु न वा तत्रापि धातुजन्योपस्थिति आवश्यकम् अस्ति, तदेव लिखितं धातुजन्य भावनोपस्थिति, भावना नाम क्रिया, इति हेतुत्वस्य क्लिप्तत्वात्, इति हेतु अस्माभिः स्वीकार्यः, शेषं नयर्थ निर्णये वक्ष्यते। ग्रंथकारोपि वदति अयबो यदि नय विषये एव बहु चर्चा क्रियते चेत् तदा कदाचित् अद्य प्रकरणस्य समाप्ति न स्यात्, नयर्था सत् प्रकीर्तिता, अतः तस्य नयर्थ प्रकरणे एव विस्तरेण व्याख्यानं भविष्यति, अत्र नयर्थ विषये एतावानेव पाठः भवेत्। पुनः वदति यस्य च भावेन भावलक्षणम्, तत्र अत्र यस्य च भावेन भावलक्षणम्, अस्मिन् सूत्रे हि यद् भावपदम् अस्ति तत् क्रियावाचकः अस्ति, यस्य च अस्य सूत्रस्य यदा प्रयोगः क्रियते तत्रापि क्रियायामेव अन्वयः, अतेव यस्य च भावेन भावलक्षणम् इति सूत्रेण या तत्र सप्तमी विभक्ति क्रियते सा क्रियायामेव क्रियते, यत्र क्रिया क्रियान्तरं लक्ष्यते, यत्र क्रिया क्रियान्तरं लक्ष्यते तभावेन इत्यस्य अर्थः अस्ति क्रियया, तभावशब्दस्तु भयन्तः अस्ति अतः पुल्लिङ्गे प्रयुज्यते, परञ्च क्रियाशब्द स्त्रीलिङ्गे अस्ति अतः क्रियया, एतेन ज्ञायते अस्मिन् सूत्रे हि भावपदं क्रिया, तत्क्रियया यत् यत्र क्रियान्तरं लक्ष्यते, लक्ष्यते नाम लक्षणया बोध्यते, साक्षात् बुध्येत् न वा बुध्येत् लक्षणया बुध्यते, प्रकारान्तरेण बुध्यते, तत्रापि तत्र क्रियायाम् अन्वयः आवश्यकः। गोसु दुह्यमाना सुगतः, कश्चित् पृष्टवान् अयि भो स कदा गतः, त उत्तरमस्ति गोसु दुह्यमानासु गतः, यथा त्वं गोदोहन कर्मणि लग्नः आसीत् तदैव स गतः इति, गमनक्रियायां क्रिया गोदोहनक्रिया गमनक्रियाया ज्ञानं भवति, अतः अस्य सूत्रस्यापि अस्य अनेन सूत्रेणापि यत्र सप्तमी विभक्ति क्रियते क्रियायोगे एव क्रिया स अन्वये सत्यपि, तदेव लिखितमस्ति यत्र भावार्थक भावशब्देन, भावार्थक भावशब्देन अर्थात् क्रियार्थक भावशब्देन तद्योगे साधुत्वान्वाख्यानलाभात्, तद्योगे एव वाक्यस्य साधुत्वस्य अन्वाख्यानं ग्रन्थकारे क्रियते सूत्रकारे क्रियते, अतः तत्रापि क्रियास अन्वय आवश्यकः। स्वस्थी चादादरे इति तद् अग्रिमसूत्रेपि चकाराद् यस्य च भावेन इत्यायातीत्यर्थः, वदति अयि भो षष्ठी चादादरे यत् सूत्रम् अस्ति तत् सूत्रं तु यस्य च भावेन भावलक्षणम् एतस्मात् सूत्रात् समनन्तरमेव अस्ति, तदा वदति अतेव अस्मिन् सूत्रेपि तस्यानुवृत्तिर्जायते यस्य च भावेन भावलक्षणम् इति सूत्रस्य अनुवर्तिर्जायते, तत्रैव लिखितमस्ति इति तदग्रिमसूत्रेपि
चकारात् षष्ठी चानादरे षष्ठी चानादरे तो अना षष्ठी चानादरे इति यत् सूत्रम् अस्ति तत्र चकारेण पूर्व सूत्रस्य यस्य च भावेन भावलक्षणम् इत्यस्य अनुवृत्तिरायाति अत्रापि क्रियास अन्वय अस्तेव तथा तत्जोगे भवति आदराधिक्ये अर्थे द्योत्ये तत्र षष्ठी सप्तमी भवति रुदति रुदतः पुत्रस्य पुत्रे वा पिता प्राब्राजीत तरुदन्तं पुत्रम् अनादित्य संजस्तवान् इति अर्थः अस्ति तत् प्राब्राजीत इति यद् ब्रज गतौ क्रिया वर्तते लुङ्लकारे प्रयोगः अस्ति प्र उपसर्ग बला तत्र संन्यस्तरूपः अर्थः गम्यते यतो हि उपसर्ग गतिस्त्रिधा धात्वर्थं बाधते कश्चित् कश्चित् तम तदनुवर्तते विशिनष्टि क्रियारूपम् उपसर्ग गतिस्त्रिधा अतः उपसर्ग बलेन तत्र ब्रज इत्यस्य संन्यस्तवान् इति अर्थः अस्माभिः स्वीक्रियते इति साधुत्वमिति इत्थञ्च अष्टसु एतेषु स्थलेषु यदि क्रियायाम् अन्वयः स्यात् तदा तेषां साधुत्वं स्वीक्रियते यदि एतेषाम् अष्टविधानां यत् पूर्वोक्ता वर्तन्ते तेषां क्रियायाम् अन्वयः न स्वीक्रियते चेत् तदा तेषां साधुत्वं न पुनः पृच्छत् साधुत्वं भवता उक्तं साधुत्वं नाम किमिति साधुता किमिति उच्यते तदा वदति तत्स्वरूपं वक्ष्यते तद्विषयेपि अनन्तरं वक्ष्यते इदानीं समयः नास्ति परचाहं वच्मि तत्र साधुत्वं नाम भवति परिनिष्ठितत्वं व्याकरणनियमेन यत् सिद्धं भवति तत् साधुत्वं साधुत्वं पुण्यजनकतावच्छेदकधर्मरूपम् यस्य शब्दस्य प्रयोगेन पुण्यः जायते तत् पुण्यजनकतावच्छेदकरूपं यद् भवति तत् साधुत्वं तत्परिनिष्ठितत्वम् एव भवति पुनः परिनिष्ठितत्वं किम् इति न प्रष्टव्यः यदि प्रक्षति चेत् तदा वक्ष्यामि अप्रवृत्तनित्यविद्युद्देश्यतावच्छेदकानाक्रान्तत्वं परिनिष्ठितत्वम् अर्थात् यस्य शब्दस्य साधुत्वे ये नित्यनियमाः अपेक्षिताः आसन् ते सर्वेऽपि नियमाः तत्र युक्ताः न कश्चन एकोऽपि नित्यनियमः त्यक्तः एतादृशो यः शब्दः एतादृशं यत् पदं तदेव परिनिष्ठं पदं परिनिष्ठितं पदं भवति यथा हि सोधी उपास्यः नास्ति परिनिष्ठितत्वं यतो हि अत्र इको यणचि इति सूत्रस्य नित्य शास्त्रस्य प्रवृत्तेः इदानीम् आकांक्षा अस्ति शुद्ध्युपास्यः इति परिनिष्ठितत्वं वर्तते अत एव न कश्चित् ब्रूते भगवान् विष्णुः शुद्धि उपास्यः वर्तते सर्वे एवं वदन्ति भगवान् विष्णुः शुद्ध्युपास्यः वर्तते अतः साधुत्वं नाम पुण्यजनतावच्छेदकरूपत्वं तदेव परिनिष्ठितत्वम् अतः एतेषु अष्टसु स्थलेषु यदि क्रियायाम् अन्वयः क्रियते चेत् तदा साधुत्वम् इति तक्रियैवेति तक्रियैव क्रिया एव सम्बन्धः इति अस्ति इदानीं तस्याः एव कारिकायाः व्याख्यानं मूले अस्ति अयं भावः भूवादिसूत्रादिषु प्रायश क्रियाशब्देन भावना व्यपदेशात् तत्र तस्य साङ्केतिकी शक्तिः इति वदति अयि भो भूवादयो धातवः इति सूत्रेण यः धातुसंज्ञा क्रियते तत्र धातुशब्देन भावना एव अर्थः भावना नाम व्यापारः एव अर्थः अस्ति भावना एव अर्थः तु भूवादिसूत्रादिषु न केवलं भूवादि यत् सूत्रम् अस्ति अन्यत्र क्वापि यदि धातुः चर्चा क्रियते चेत् तदा क्रियाशब्देन भावना व्यपदेशात् क्रियाशब्देन भावना या एव मुख्यत्वेन व्यवहारः व्यपदेशो नाम मुख्यव्यवहारः तद्भावनारूपेणैव क्रियाया व्यवहारः क्रियापदस्य व्यवहारस्तु भावनारूपेणैव क्रियते इति
तत्र तस्य सांकेतिकी शक्ति क्रिया इत्युच्य माने भावना यथा संज्ञा भवति सांकेतिकी शक्ति यथा संज्ञा भवति सांकेतिकी शक्ति यस्य या संज्ञा क्रियते तया संज्ञा सजनेर व्यवह्रियते तथैव क्रियापदेन भावना सांकेतिकी शक्ति अस्ति इति ज्ञातव्यम् वदति कदाचित् क्रियापदेन तु फलमपि ज्ञायते सत्यम् सत्यम् क्रियते क्रियते या क्रियते या सा क्रिया इति व्युत्पत्त्या कदाचित् फलमपि अर्थात् क्रियते चिन्ता मास्तु प्राधान्येन सर्वत्र भावनाया एव व्यापारस्यैव बोधा जायते कदाचित् फलस्यापि बोधा जायते तेन हानिर्नास्ति तथैव लिखितं फलांशे क्वचित् कः फलांशे अर्थे क्वचित् कः प्रयोगः दृश्यते अस्तु नाम यदि भवति चेत् हानिर्नास्ति क्रियते इति यौगिक प्रयोग क्रियते या सा क्रिया इति यौगिक प्रयोग फलांशे फलं फलांशरूपः यः अर्थः अस्ति स तु यौगिकः अस्ति परञ्च भावनारूपः यः अर्थः अस्ति स तु रूढिः वर्तते तदा कस्य प्राबल्यं रूढिर्योगाद् बलीयसि इति सिद्धान्तः अस्ति तो योगबलेन यः अर्थः गृह्यते अरूढ्या यः अर्थः गृह्यते यदि रूढ्यार्थस्य सङ्गतिर्जायते तदा रूढ्यार्थः एव ग्राह्यः तेन अत्र धात्वर्थभावना एव प्राबल्यं भवति अत एव अस्माभिर्वैयाकरणैः भावनायामेव अन्वयः भवति अधात्वर्थ व्यापारस्य वशाद्बोधे विशेष्यत्वम् अङ्गीक्रियते अन्यत् किमपि कारणं नास्ति तदेव लिखितमस्ति तथा च संज्ञाशब्दस्य अनपेक्ष्य प्रवृत्तत्वेन बलवत्वात् भावनान्वये एव साधुता मन्यते अत एव संज्ञाशब्दस्य अनपेक्ष्य संज्ञाशब्दस्य अनपेक्ष रूढ्या संज्ञा अर्थस्य बोधा जायते भावना अर्थस्य तस्य अपेक्षां कृत्वा फलांशे नैव प्रामुख्यं यदि स्वीक्रियते एतत् उचितं नास्ति यतोहि तत्रैव लिखितम् अस्ति बलवत्वात् भावनान्वये एव साधुता मन्यते रूढिर्योगाद् बलीयसि यदि नियमेन इति सिद्धान्तेन तत्र संज्ञारूभूतस्य रूढ्यर्थरूपस्य भावनाया बलवत्वम् अस्ति अत एव बलवत्वम् अस्ति अत एव संज्ञाशब्दप्राबल्यात् अरथन्तरम् उत्तरा आग्रन्थपठित ऋक्ष्वेव ज्ञेयं न तु भेदे तदुत्तरपाठ्य पठ्यमान ऋक्षु इति नवमे निर्णीतम् मीमांसायाः अयं विषयः अस्ति अत्र तत्र मीमांसायां रथन्तरम् इति एकं पदम् अस्ति रथन्तरं पदस्य रथन्तरं साम् इत्यपि अर्थः परञ्च अत्र रूढ्या किं गृह्यते तदेव लिखितम् अस्ति रथन्तरं यत् अत एव संज्ञाशब्दप्रावल्या यदि रथन्तरम् इत्यस्य संज्ञाशब्देन ग्रहणं क्रियते तदा संज्ञारूपेण रूढ्या तस्य बलवत्वात् रथन्तरम् उत्तरा ग्रन्थपठितऋक्ष्वेव ज्ञेयं तत्र व्याख्यानं वर्तते रथन्तरम् उत्तरा पठित अर्थात् इतो अग्रे पठितो यो रिङ् मन्त्रः तस्मिन् अर्थे अस्ति तदा तत्र संज्ञाबलात् रथन्तरपदस्य उत्तरा ग्रन्थपठिते ऋक्षु एव ज्ञेयं न तु भेदे न तु रथन्तरपदेन सर्वत्र अस्माभिः स एव अर्थः अत्र उत्तरपाठरूपः अर्थः अत्र संज्ञाबलात् गृह्यते इति तत्संज्ञया तस्या शक्ति नियन्त्रिता भवति एतेनापि संज्ञाया बलवत्वम् इति नवमे निर्णीतम् इति मीमांसाग्रन्थे निर्णीतम् अस्ति इतोप्यधिकं जिज्ञासु तत्रैव द्रष्टव्यं जिज्ञासुभिः तत्रैव द्रष्टव्यम् अथ पुनः वदति
किंच फलांशोपि भावनायां विशेषणम्। फलांशोपि भावनायां विशेषणम् वदति अयि भो अहं मन्ये धातोः अर्थद्वयं भवति फलं व्यापारश्च। अस्माकं वैयाकरणानां मतं परञ्च तत्रापि फलं तु व्यापारे विशेषणे विशेषणरूपेणैव अन्वेति। फले प्रधानं व्यापारः इति प्रथमायां कारिकायामेव उक्तं। फलव्यापारयोर्धातुराश्रये तु तिङस्मिता फले प्रधानं व्यापारः। तत्र फलांशस्य विशेषणं भवति, व्यापारस्य विशेष्यत्वं भवति। तदा को एतादृश कः एतादृशः जनः यः विशेष्यं तिरस्कृत्य अनादृत्य विशेषणेन सह सम्बन्धं कुर्यादिति तदेव वदति। एवमेव कारकाण्यपि क्वचित् तथा भूतानि। कारकाण्यपि व्यवहार विशेषणान्येव वर्तन्ते। तिङर्थस्तु विशेषणं तत्रैव लिखितम् अस्ति। तत्तिङः ये चत्वारः अर्थाः सन्ति कर्तृकर्मसङ्ख्याकालः, तत्र कर्तृकर्म ये कारकी वर्तेते तदपि विशेषणम्, अफलांशोऽपि विशेषणम्। तदा विशेषणस्य विशेषणेन अन्वयः कुतः? यद्विशेषणं भवति तत् तु विशेषेण अन्वयेन स्यात्। तत्फलमपि विशेषणम्, अकारकमपि विशेषणम्। तदा विशेषणस्य विशेषणेन अन्वयः कर्तुं न शक्यते। तत्रापि प्रमाणम् अस्ति, लिख्यते गुणानां च पदार्थत्वात् असम्बन्धः समत्वात् स्यात् इति जैमिनीसूत्रम्। जैमिनीसूत्रं वाक्यार्थबोधे तु मीमांसायाः एव प्रामाण्यम् अस्माभिरङ्गीक्रियते। तदा जैमिनीसूत्रं वर्तते गुणानां परार्थत्वात्। ये गुणाः भवन्ति ते तु परार्थाः एव भवन्ति, परेभ्यः एव भवन्ति। परार्थत्वात् असम्बन्धः समत्वात् तत्तेषां गुणानां परस्परं सम्बन्धो न भवति, समत्वात् यतोहि ते समानाः भवन्ति। तत्तदा फलांशमपि फलांशोऽपि तत्र विशेषणम्, अकारकमपि विशेषणम्। तदा कारकस्य विशेषणस्य फलांशेन अन्वयः कथं कर्तुं शक्यते? अत एव मया उच्यते व्यापारेणैव अन्वयो भवति इति। तदेव लिखितम् इति न्यायेन सर्वे सेवका राजानमिव। कस्यचिद् राज्ञः अनेके सेवकाः भवन्ति, ते सर्वेपि सेवकाः तु राजानमेव सेवते, एवं तु न भवति यत् कश्चित् सेवकः सेवकस्यापि सेवां करोति। यदि गृहे बहु कार्यम् अस्ति तदा स्वामिना भृत्यद्वयं करिष्यते, एवं तु नास्ति यदि भृत्योऽपि स्वयं भृत्यं करोति, अयि भो मया सर्वं कार्यं न क्रियते, तत्त्वया मदीयं कार्यं कर्तव्यम् अर्थं साहाय्यम् इति न भवति। अतः यथा सर्वेपि सेवका राजानम् इव, यथा राजानम् एव सेवन्ते तथैव भावनायामेव परस्परनिरपेक्षाणि अन्वीयन्ति। अतः यावन्ति विशेषणानि भवन्ति तावन्ति सर्वाण्यपि मुख्य भावनायामेव मुख्यभूतायां भावनायामेव अन्वयन्ति इति सिद्धान्तः। लौकिकोऽपि व्यवहारः दृश्यते, नहि भिक्षुको भिक्षुकान्तरं याचितुमर्हति। कश्चित् भिक्षुकः अस्ति, स भिक्षुक उपेत्य नहि वदति किमपि दद्यादिति, स स्वयं वदति अहमपि तथैव। यथा आसीत् कश्चित् भिक्षुकः कस्यचित् गृहं गत्वा उक्तवान् देहि मह्यं किमपि, गृहस्वामी निर्गत्य वदति मम पार्श्वे किमपि नास्ति, स वदति तत्र पात्रं गृहीत्वा मया सह चल। यदि तव पार्श्वेपि किमपि नास्ति चेत् तदा पात्रं गृहीत्वा मया सह चल। यत् त्वमपि भिक्षुकः
अहमपि भिक्षुकः। अतः नहि भिक्षुको भिक्षुकान्तरं याचितुमर्हति। सत्यस्मिन् अन्यस्मिन् अन्य सति अन्यस्मिन् अभिक्षुके। यदि कश्चित् अभिक्षुकः अस्ति चेत् तदा तम् अभिक्षुकम् अभिक्षुकम् एव याचते, नहि भिक्षुकम् याचते इति। नहि भिक्षु अस्ति, अतः न्यायेन फलं त्यक्त्वा भावनायामेव आनयन्तीति मीमांसकाः अपि मन्यन्ते। मीमांसकाः अपि वदन्ति यत् फले अन्वयः न अपि तु भावनायामेव अन्वयः, व्यापारे एव अन्वयः भवेत्। एवञ्च विशेष्यतया कारकादिप्रकारकबोधं प्रति धातुजन्यभावनोपस्थितर्हेतुः इति कार्यकारणभावस्य क्लिप्तत्वात्। एवं सिद्धान्तितं यद् विशेष्यतया कारकादिप्रकरणबोधं प्रति यदि कश्चित् विशेषरूपेण आत्मानम् उपस्थापयितुं शक्नोति कारकदिप्रकर प्रकारकं बोधं प्रति, एवं च कारकादिप् प्रकारकं विशेषणं भवेत्, तदा धातुजन्यभावनोपस्थिति हेतु धातुजन्याजा भावना धातुपदबोध्याजा भावना तस्याः भावनायाः उपस्थिति एव कारणं भवति शाब्दबोधे इति कार्यकारणभावस्य क्लिप्तत्वात्। अयमेव कार्यकारणभावः अस्माभिः ग्राह्य स्वीकर्तव्यः इति। यत्रापि पक्ता पाचकः इत्यादौ भावना गुणभूता तत्रापि क्लिप्तकार्यकारणभावानुरोधेन तस्यामेव अन्वयः इत्यवशीयते इत्यादि भूषणे प्रपञ्चितं वदति। अयि भो, एतत्तु सत्यमस्ति, समीचीनं भवता उक्तं, परञ्च क्वचित् धात्वर्थः धात्वर्था या क्रिया सा गुणीभूता भवति, गुणभूता भवति, प्रत्यर्थस्य प्राधान्यं भवति इति तु भवता वैयाकरणेनापि अङ्गीक्रियते। तदा यथा च कृदन्तस्थले तत्र प्रकृतप्रत्यर्थयो प्रत्यर्थस्यैव प्राधान्यम् इति भवता अङ्गीक्रियते, तदा कृदन्तस्थले पक्ता इत्यत्र त्रिजर्थकर्तुः एव प्राधान्यम्। एवं च ध्वनि श्रूयते न वा? श्रूयते श्रूयते सम्यक्तया श्रूयते। यत्रापि पक्ता अत्र त्रिच् प्रत्ययः यः अस्ति कर्त्रर्थको त्रिच् प्रत्ययः, तत्र त्रिच् प्रत्यर्थस्यैव प्राधान्यम् अस्ति। एवं पाचकः इत्यत्र णवुलस्य कर्त्रर्थकस्य णवुलस्यैव प्राधान्यम् अस्ति। तदा धात्वर्था यः भावना अस्ति, या भावना अस्ति तस्याः भावनायास्तु तत्र गुणीभूता सा भावना अस्ति। तदा वदति यः पक्ता पाचकः इत्यादौ भावना गुणभूता तत्रापि क्लिप्तकार्यकारणभावानुरोधेन तस्यामेव अन्वयः। तत्रापि भावना अस्ति, क्रिया अस्ति, सा क्रिया गौणीभूता भवेत्, सा क्रिया मुख्यभूता भवेत्, तत्र भावनायाम् अन्वयः भवत्येव। अतः प्रत्यर्थस्य प्राधान्यविषयेपि यदि गौणीभूतापि क्रिया अस्ति तत्रापि प्रत्ययस्य क्रियायामेव अन्वयः भवति, तत्रैव अस्ति अवशीयते इत्यादि भूषणे प्रपञ्चितम्। एतदपि भूषणे अस्माभिः कौण्डभट्टैः प्रपञ्चितमिति। केचित् तु भूतले घट देवदत्तो घटम् इत्यादौ अन्वयबोधाकाङ्क्षादि निवृत्त्यो आदर्शनान् न तद्व्यतिरेकेन साधुत्वलाभ इत्याहु। अत्र केचन वदन्ति अयि भो भूतले घटः, अत्र वाक्ये तु क्रिया नास्ति, यदि क्रिया नास्ति तदा एतदिमात्यं साधु न स्यात्, साधुता अत्र न स्यात्। तदा वदति अथवा देवदत्तो घटम्, अत्रापि वाक्यं नास्ति। तदा वदति अयि भो सर्वं वाक्यं क्रियया परिसमाप्यते,
यावत् क्रियायाम् अन्वयः न भवति तावत् निराकांक्ष बोधो न भवति। तो निराकांक्ष बोधाय क्रियायाम् अन्वय आवश्यक, अतः न दृश्यते चेत् तत्र अध्याहार कर्तव्य। यावत् अध्याहार न क्रियते तावत् निराकांक्ष बोधः भवितुं नार्हति। अत केचित्तु भूतले घटः देवदत्तो घटम् इत्यादौ अन्वय बोधाकांक्षा निवर्तयो अदर्शनात्, अर्थात आकांक्षा बोधाया निवृत्तिर्न जायते न तद व्यतिरिक्तेन साधुत्वम्, अतः क्रियां विना तस्य साधुत्वं नांगीकर्तुं शक्यते। अतः एतादृश स्थलेष्वपि अस्माभिः तत्र क्रियाया अध्यारः नूनं कर्तव्य एव इति। पुनः इदानीं नैयायिकः आगत्य किमपि वदति, अत्र नैयायिकः किमपि वदति, क्षणं जले। हा अस्तु, अवश्यम् अवश्यम् अवश्यम्। सम्यक् अभिबुध्यते वा भवद्भिः छात्रैः? बुध्यते आचार्य। इदानीं कारिकात्रे अवशिष्टमस्ति। हा हा, चिन्ता मास्तु। हा अस्तु, इदानीम् इदानीम् अहं दृश्ये भवद्भिः? सत्यं सत्यं दृश्ये। हा हा, तदेव लिखितम् अस्तु। अत्र नैयायिका वदन्ति, अयि भो क्वचिद् क्रियां विनापि बोधः भवत्येव, पर्वतो वह्निमान् सोमवत्वात् महानसादिवत्। अत्र वाक्ये क्रियापदं नास्ति, तत्रापि बोधः भवत्येव। भवता उच्यते क्रियापदं विना बोधः भवितुं नार्हति, तदा पर्वतो वह्निमान् धूमवत्वात् महानसवत् इत्यत्र तु क्रियां विनापि बोधः भवति। अग्रे वक्षते, तद्विषये उच्यते। कारिका अस्ति, प्रथमं कारिका श्रोतव्य अस्माभिः। यदि पक्षेऽपि वत्यर्थः कारकञ्चनयादिषु अन्वेति त्यज्यतां तर्हि चतुर्थ्या स्युः स्पृह कल्पना। पक्षेऽपि वत्यर्थः, तत्र महानसवत् इति यः दृष्टान्तः दत्तः अस्ति, पर्वतो वह्निमान् धूमवत्वात् महानसवत्, अत्र यः दृष्टान्तवाक्यम् अस्ति तत्र वत् पदेन सदृशः गृह्यते। अस्य सदृशस्य पक्षे पर्वते अन्वयः अस्ति। भवता तु उच्यते बत्यर्थस्य क्रियायाम् अन्वयः, बत्यर्थस्य क्रियायाम् अन्वयः भवता उक्तम्, परञ्च अत्र बत्यर्थस्य क्रियायाम् अन्वयः नास्ति, पक्षे अन्वयः अस्ति। तदा भवतां यः सिद्धान्तः तस्य सिद्धान्तस्य तदा वदति, तत्र ध्यानं करिष्यति, तदेव अग्रे चर्चा करिष्यते। तो कारिकाया व्याख्यान स्वयं कृतम् अस्ति। यदि पक्षेऽपि वत्यर्थः कारकञ्च नयादिषु अन्वेति त्यज्यतां तर्हि चतुर्थ्या स्पृहि कल्पना। अग्रे वदति, तदा चतुर्थी विभक्तिम् अवलोक्य स्पृह धातोः तत्र ध्यारः कर्तव्य। स्पृहे रिप्सिता इति सूत्रेण चतुर्थी भवति। यदा तत्र अध्याहारेणैव क्रियते चेत् पर्वतो वह्निमान् धूमवत्वात् महानसवत्, तदा पुष्पेभ्यः इति चतुर्थीं दृष्ट्वा स्पृहयति क्रियाया अध्याहारः कर्तव्यः, परञ्च तत्र तथा न क्रियते। तदा तु स्पृहे रिप्सिता इति अनुशासनबलात् क्रियते, पर्वतो वह्निमान् धूमवत्वात् महानसवत् इत्यत्र अनुशासनं विना क्रियते। एकत्र अनुशासनं विना अपरत्र अनुशासनेन इति अर्धचरति न्यायः।
यदि अनुशासनम बिना कर्तव्यम सर्वत्र अनुशासनम बिनैव कर्तव्यम, यदि अनुशासनेन कर्तव्यम चेत सर्वत्र अनुशासनेन कर्तव्यम। अर्धस्थले अनुशासन बलेन क्रियते अर्थस्थते अनुशासनम बिनैव क्रियते इति अर्धजरति न्यायः तदेव व्याख्याति। पर्पतो वर्णिमात् धूमात् महानसवत् भूतले न घटः भूतले घटः इत्यादि पदात् इत्यादिषु वाक्येषु क्रियाया अध्याहारः क्रियते। यदा क्रियाया अध्याहारः क्रियते तथैव एवम् आदिषु अनुशासन विरोधेपि किमपि तथा अनुशासनम नास्ति कि तथा किमपि सूत्रम नास्ति तथापि तत्र क्रियायाः अन्वयः तत्र भवता क्रियते अध्याहार क्रियते। इत्यादिषु अनुशासन विरोधेपि अनुशासनम किमपि पाणिनि सूत्रम नास्ति यदि साधुत्वम् साधुत्वम् अन्वय बोधश्च अभ्युपेयते साधुत्वम् अपि भवता अङ्गीक्रियते अन्वय बोधोपि भवता क्रियते चेत् तर्हि चतुर्थ्या स्पृह कल्पनापि त्यज्यता। तदा पुष्पेभ्यः इति चतुर्थीं विभक्तिं दृष्ट्वैव स्पृहयति इति क्रियाया अध्याहारः कर्तव्यः। तदा कश्चित् पृच्छति अयि भो पुष्पेभ्य स्पृहयति इत्यत्र चतुर्थी कथमिति तथा झटिति भवान् वदति अयि भो सूत्रम् अस्ति स्पृहेरीप्सितः। अत्र तु अनुशासन बदलेन पुष्पेभ्य चतुर्थी अस्ति इति दर्शयते अतत्र अनुशासनं विनापि दर्शयते इति अनुशासनानाम् अनुरेध अनु अनुरोध तौल्ये अर्धजरतीयम् अयुक्तमिति। अनुशासन अनुरोध तौल्ये यदि अनुशासनम् स्यात् अनुशासन बलेन यदि पुष्पेभ्यः स्पृहयति इत्यत्र क्रियते तत्रापि कर्तव्यम् अनुशासन बलेन परञ्च तत्र अनुशासनं विना क्रियते अत्र अनुशासन युक्त्या क्रियते इति उचितं नास्ति। तत्र वैयाकरणैरेव समाधानं दीयते। एवं कर्त्रादौ विहितानाम् इनादीनां क्रियैव अन्वयः इति। इदानीं तत्र कर्त्रादौ अर्थात् कर्त्रर्थे कदाचित् विहितानाम् इनादीनाम् इनि प्रत्ययो भवति तदा क्रियैव अन्वयः तस्यापि क्रियायाम् एव अन्वयो भवति। इत्याह अविग्रहा गताधिष्ठा यथा ग्रामादिकर्मभिः क्रिया सम्बध्यते तद्वत् कृतपूर्व्यादिषु स्थिता। वदति कदाचित् यः धात्वर्थस्य यत्र प्राधान्यं न भवति विशेषणत्वं भवति तत्रापि कदाचित् यथा कृदन्तस्थले उदाहरणं दीयते कारिकाय व्याख्यानम् अस्ति न विविच्य ग्रहः अविग्रह इत्यस्य अर्थः क्रियते न विविच्य ग्रह ग्रहणं यस्या स अविग्रह अर्थात् तत्र ग्रहणं साक्षात् अर्थबलेन न क्रियते मुख्य अर्थरूपेण न गृह्यते ग्रहणं क्रियते अपि तु गौणरूपेण क्रियते गुणीभूता इति यावत् तदेव लिखितम् अस्ति गुणीभूता इति यावत्। यथा च ग्रामं गतः इत्यत्र प्रत्यार्थगुणीभूतापि क्रिया मया उक्तमेव कृदन्तस्थले तु प्रत्यार्थस्यैव प्राधान्यं भवति तदा गता इत्यत्र यो हि तत्प्रत्ययः तस्यैव अर्थस्य प्राधान्यम् अस्ति तस्य तत्प्रत्ययस्य प्राधान्यं भवति अत्र गत्यर्थको यः धातुः भवति तस्मात् तु कर्तरि अपि तत्प्रत्ययः क्रियते गत्यर्था कर्मक इति सूत्रेण एवं च कर्मणि अपि प्रत्ययः क्रियते तदा वदति यथा ग्रामं गतः इत्यत्र तत्प्रत्यार्थगुणीभूतापि क्रिया यत्र प्रत्यार्थस्य प्राधान्यम् अस्ति एवं च क्रियायाः
तत्र गत्यर्थ क्रियायाः तत्र अपगुणीभूतता अस्ति। तगुणीभूतापि क्रियाग्रामादि कर्म भी संबध्यते। गुणीभूतापि क्रिया अस्ति तदापि ग्राम ग्रामादि भी सह संबंध जायते। तमया पूर्वम उक्तम यत्र प्राधान्य भूता क्रिया भावना अस्ति तत्र तु अन्वय सर्वता भवत्येव। परंच यदा कदाचित गुणी भूतापि क्रिया अस्ति तत्रापि यदि अन्वय भवति तदापि हानिर नास्ति। अतः प्राथम्येन बहुधा अस्माभिः मुख्यार्था या व्यापारा भावना अस्ति तत्रैव अन्वय क्रियते। कदाचित अगति गत्या यदि व्यापारस्य तत्र प्राधान्यं न भवति क्रियाया यत्र प्राधान्यं न भवति तत्रापि तस्याः क्रियाया अपि तस्यां क्रियायामेव अन्वया भवति। तत्रैव लिखितमस्ति क्रिया गुणीभूतापि क्रिया ग्रामादि कर्म भी संबध्यते। ग्रामादि कर्म भी सह संबंध जायते एव। तथा कृतपूर्वी कटम इत्यत्रापि गुण गुणभूत गुणभूता इन्यादि कृतपूर्वी कटम अत्र कृतपूर्वाच्च परपूर्वं पूर्वादिनीति सूत्रं वर्तते। पूर्वी इति भवति पुनः सूत्रम् अस्ति सपूर्वाच्च कृतं पूर्व पूर्वम् अनेन इति कृतपूर्वी। अत्र धात्वर्थस्य अप्राधान्यम् अस्ति तथापि अप्राधान्ये सत्यपि तत्रैव लिखितम् अस्ति इत्यत्रापि गुणीभूता या क्रिया अस्ति इन्यादिभिः अन्वति इनि प्रत्येन तस्यापि अन्वया भवत्येव। अतः यत् सर्वत्र यत्र प्रधानी भूता भावना रूपा तत्र तु अन्वया भवत्येव। परञ्च यत्र क्रियायाः प्राधान्य नापि भवति तत्या अपि क्रियायाम् अन्वया भवत्येव इति अस्ति। तदर्थं तदा वदति अयि भो एतत्तु अस्माभिः स्वीकृतम्। परञ्च यदा वृत्ति क्रियते तदा तु वृत्ति वृत्तौ तु तत्र साहित्ये एव शक्ति स्वीक्रियते अस्माभिः एकार्थी भाव रूपा। या पंचसु वृत्ति वर्तते तदा पंचसु अपि वृत्तिषु एकार्थी भाव रूपा एव शक्ति अस्माभिः अंगीक्रियते। तद् विषये इदानीं चर्चा क्रियते। न च वृत्ति मात्रे समुदाय शक्तेर वक्ष्यमाणत्वात्। वक्ष्यमाणत्वात् वदति यतो हि इदानीं समास शक्ति अनन्तरम् अस्ति प्रकरणम्। अतः समासशक्ति विषये अस्माभिः वृत्तिविषये अस्माभिः चर्चा करिष्यते। तवक्षमाणत्वाद् इति वदति समुदाय वृत्तिमात्रे अर्थात् या पञ्चधा वृत्ति अस्ति कृत्तद्धित् समास सनाद्यन्त धातुरूपा कृत्तद्धित् समास एकशेष सनाद्यन्त धातुरूपा या पञ्चवृत्तयः भवन्ति सन्ति तत्र समुदाय शक्तिरेव अस्माभिः अङ्गीक्रियते। भावना पदार्थैकदेशे कथं तत्राद्वयः। पदार्थैकदेशे इति कथं तत्राद्वयः इति न च वाच्यते। सिद्धान्तोऽपि वर्तते पदार्थ पदार्थे नान्वेति न तु पदार्थैकदेशेन। एकस्य पदार्थस्य योष्यर्थः स पदार्थान्तरेणैव अन्वेति न तु पदार्थस्य एकदेशेन। वेदा प्रमाणम् इत्यादिषु स्थलेषु बहुधा चर्चा अस्ति। अतः तावत् कश्चित् दीर्घः पशु न उच्चायेत यदा स सर्वावयव दीर्घत्वेन व्यभिहृतः स्यात्। यथा दीर्घो पशु इत्यत्र पशुरेकदेशस्य लाङ्गूलस्य पुच्छस्य वा दीर्घत्वे दीर्घो पशु इति न व्यवहारः। यदि सर्वावयवो तस्य दीर्घः स्यात् तदा दीर्घः पशु वक्तुं शक्यते। पशुरेकदेशस्य लोमलाङ्गूलस्य दीर्घत्वे दीर्घो पशु इति न व्यवह्रियते। पदार्थ पदार्थेनान्वेति न तु पदार्थैकदेशेन। एवमेव घटस्य एकदेशस्य घटस्वन्य घटत्वस्य नित्यत्वेऽपि नित्यो घट इति व्यवहारः न दृश्यते। यतो हि घटत्वं तत्तु पदार्थैकदेशः।
यज्जात्याकृति व्यक्तयः पदार्थः जाति आकृति व्यक्ति इति त्रितः संबलितं पदार्थः भवति। तदा जाति यद्घटत्वं तस्तु पदार्थैकदेशः तस्य नित्यत्वेपि नित्यो घट इति व्यवहारः न क्रियते इति। यदा समस्त वाक्यं स्यात् अथवा यत्र काचिद् वृत्तिरस्ति तत्र वृत्तेः एकदेशे कुतः अन्वयः। तदा वदति अयो चिन्ता मास्तु अन्वयः भवति तत्र समाधानम् अस्ति तद्विषये अस्ति। तन्नित्यसाकाङ्क्षेषु एकदेशेऽपि देवदत्तस्य गुरुकुलं चैत्रस्य नप्ता इत्यादौ इव अन्वयाभ्युपगमा। वदति दृष्टान्तं तत्र दत्तमस्ति यद्देवदत्तस्य गुरुकुलं। प्रथमं तु चर्चा क्रियते सविशेषणानां वृत्तिर्ना वृत्तस्य च विशेषणयोगो न। सविशेषणानां वृत्तिर्न वृत्तस्य च विशेषणयोगो न। अत्र यथा ऋद्धस्य राजपुरुषः इति अस्ति वाक्यं, तत्र पुरुषस्य विशेषणीभूतो यो हि ऋद्धपदं तस्मिन् ऋद्धपदे पुनः ऋद्धस्य राजपुरुषः पुरुषस्य विशेषणीभूतो यो हि राजपदं तस्य विशेषणीभूते एकदेशे राजपदे पुनः ऋद्धस्य अन्वयो भवितुं नार्हति सविशेषणानां वृत्तिर्न अवृत्तस्य च विशेषणयोगो न। यद्वृत्तम् अस्ति तत्र विशेषणस्य योगो न। तदा गुरुकुलं गुरुकुलं गुरुकुलम् अत्र यद्वृत्तम् अस्ति समस्तं वाक्यम् अस्ति। तदा पुनः देवदत्तस्य इत्यस्य विशेषणस्य अन्वयः कुतः। तदा उच्यते अत्र यथा देवदत्तस्य कुलम् इत्यत्र कुलेन सह देवदत्तस्य अन्वयः भवितुम् अर्हति तथैव देवदत्तस्य गुरुकुलम् इत्यत्रापि तत्र देवदत्तस्य कुलेन अन्वयः भवितुं साकाङ्क्षम् अस्ति। अतः समस्तस्थलेष्वपि वृत्तावपि यदि तादृशं किमपि साकाङ्क्ष्यं स्यात् तदा तत्र सत्यामपि वृत्तौ तत्र वाक्यमिव प्रतीयते। यथा असमस्तस्थलं भवति तथैव भवति। तदेव लिखितम् अस्ति संबंधी शब्दः सापेक्षो नित्यं सर्वः समस्यते वाक्यवत्सा विपेक्षा हि वृत्तावपि न हीयते। यदि वृत्ति तत्र भवत्यपि तत्र वाक्यवत्सा विशिष्टा अपेक्षा विपेक्षा भवति अतः अन्वयो भवत्येव। अतः वृत्तौ सत्यामपि यदि अन्वयस्य साकांक्षा अस्ति तदा साकांक्षत्वात् तु अन्वयः भवत्येव। अतः भवता एवं न वक्तव्यं यत् सर्वत्र समस्तस्थले वृत्तिस्थले च पदार्थैकदेशेन अन्वयः भवितुं नार्हति इति। तदेव लिखितम् अस्ति तत्रैव एवं भोक्तुं पाकः इति समाधानं। हा चैत्रस्य नप्ता तन्नप्ता तु भवति पुत्रस्य पुत्रः नप्ता इति उच्यते। तच्चैत्रस्य प्रथमं तु पुत्रः अपुत्रस्य यः पुत्रः स तच्चैत्रस्य तु पुत्रेण अन्वयः पुत्रस्य तु तत्पुत्रे अन्वयः चैत्रस्य नप्ता इति कथम् अन्वयः। अतिथि लोके लोके तु तत्रापि अन्वयः दृश्यत एव। यथा सनित्यसाकाङ्क्षं यदि भवति तदा एकत्र अन्वये सत्यपि तत्र वाक्यवत् व्यपेक्षा भवति विशिष्टा अपेक्षा भवति अतः अन्वये दोषः नास्ति इति। एवं भोक्तुं का पा भोक्तुं पाकः भुक्त्वा पाकः इत्यत्रापि द्रष्टव्यः। तो भोक्तुं पाकः अस्ति पाका इत्यत्र जो पच धात्वर्था अस्ति तत्र पच धातौ तत्र अन्वयः भवितुम् अर्हति भोजनक्रियाया। एवमपि भुक्त्वा अत्र पाका पाका इत्यत्रापि पच यो हि अंशः अस्ति तत्र अन्वयः भवितुम् अर्हति। अतः एकदेशेऽपि अन्वयः भवितुम् अर्हति यतो हि नित्यसाकाङ्क्षा यत्र भवति तत्र एकदेशेऽपि अन्वयः भवितुम् अर्हति। अतः पाकः इत्यस्य एकदेशो यो हि पच धातु तत्रापि भुजक्रियायाम् अन्वयः भवितुम् अर्हति।
एवं च भुक्त्वा पाकः इत्यत्रापि द्रष्टव्यम् इति। अग्रे अस्ति एतदेव आदाय अग्रे उक्तमस्ति अति प्रसंगमासंक्य समाधत्ते कृत्वोर्थत्वा तुमन् वच्युरिति चेत् सन्ति क्वचित् अतिप्रसंगो नोद्भाव्यो अविधानस्य समाश्रयात् तवदति अयभो कृत्वोर्था ये प्रत्यया भवन्ति एक्त्वा यः प्रत्यया भवति तुमुन् यत् प्रत्यया भवति अस्य प्रत्ययस्य यथा क्रियायाम् अन्वयः भवति तथैव यदि वृत्तौ अपि किमपि पदं साकांक्षं स्यात् तदा यदि तद् एकदेशोऽपि स्यात् तदा अन्वयः कर्तव्यः यतो हि कर्तृसुच् प्रत्ययः क्रियां विना न भवितुम् अर्हति एवं च उक्त्वा प्रत्ययः क्रियां विना भवितुं नार्हति तुमुन् प्रत्ययः क्रियां विना यथा भवितुं नार्हति तत्र क्रियायाम् अन्वयः आवश्यकः तथैव वृत्तिष्वपि यदि एकदेशेन साकांक्षः वर्तते तदा तत्र तथैव अन्वयः कर्तव्यः तत्र दोषः नास्ति अतिप्रसङ्गो नोद्भाव्यः तत्र केवलदोषदृष्टिरेव न उद्भावनीया यथा एतेषु स्थलेषु क्रियायाम् अन्वयं विना सङ्गतिः नास्ति तथैव तत्र वृत्तावपि यदि एकदेशेन साकाङ्क्षम् अस्ति तदा तत्र अन्वयः कर्तव्यः इति अविधानस्य समाश्रयात् अविधानं से असमाश्रयणं कर्तव्यम् इति। भोक्तुं पाकः भुक्त्वा पाकः इत्यादौ भोक्तुं पाकः इत्यत्र भोक्तुमिति तुमुन् प्रत्यक्रियते तुमुणवलो क्रियायां क्रियार्थायां विचारयन्तु यदि क्रियार्था क्रिया उपपदे न स्यात् तदा तुमुन् प्रत्यय भवितुम् नार्हति तत्तुमुन् प्रत्यार्थं तु क्रियार्था क्रिया उपपदे आवश्यकी वर्तते तां विना तुमुन् प्रत्यय भवितुम् नार्हति तत्र अन्या काचित् गतिरेव नास्ति अतः तदेव उक्त भुक्त्वा पाकः भुक्त्वा पाकः समानकर्तृकयो पूर्वकाले समानकर्त्रियो कयो मन समानः समानौ तुल्यौ कर्ता ययोः क्रियो अर्थात् तुल्य ययो क्रियो समाना कर्ता ययो क्रिययो अर्थात क्रियाद्वयस्य यदि कर्ता समाना एकः स्यात् तदा एव तत्रत्वा प्रत्यय भवति यथा देवदत्तः भुक्त्वा व्रजति अत्र यः देवदत्तरूपः कर्ता अस्ति स एव भुङ्क्ते अस एव गच्छति व्रजति अत्र क्रियाद्वयं वर्तते एवम् एक भोजनक्रिया अभ्रजनक्रिया तत्तयोर्द्वयोः क्रिययो कर्ता देवदत्तः अस्ति तत्र द्वयोः क्रिययोः पूर्वकाले या क्रिया भवति तस्यां क्रियायां तत्र भवति त्वा प्रत्ययः तक्रियायाः कालस्य सम्बन्धः तु क्रिया एव भवति तत्पूर्वकाले तत्कालशब्दस्य सम्बन्धस्तु क्रिया सह एव भवति यदि क्रिया न स्यात् तदा तु तत्र प्रत्ययः भवितुं नार्हति अतः तत्र अगतिगति अस्ति क्रियायाम् अन्वयं विना तु एतौ प्रत्ययौ न स्याताम् इत्यादौ तुमुणवलो क्रियायां क्रियार्थायां समानकर्तिकयो पूर्वकाले इति क्रियावाचक उपपदे क्रिययो प्रथमे क्रियावाच क्रियार्था क्रिया यदि उपपदे स्यात् तदा एव तुमुन् भवति एवं च द्वितीये त्वा स्थले यदि क्रियाद्वयं स्यात् तदा तयो पूर्वोत्तरकाले विधीयमाना पूर्वकाले या क्रिया भवति तत्र तत्र त्वा प्रत्यय इति तुमुनादयो गुणभूताः भूतां ताम् आदाय यथा जायन्ते तत्र
क्रिया यद्यपि गुणभूता अस्ति तथापि गुणभूतायां क्रियायां अन्वया भवत्येव। अतः आवश्यकं नास्ति सर्वत्र प्रधानीभूता एव क्रिया स्यात्, सर्वबहुधा प्रधानीभूता क्रियायां क्रियायां भूतायां क्रियायां अन्वया भवति, परञ्च क्वचित् का यदि अप्रधानीभूता अपि क्रिया भवति तत्रापि अन्वयो भवत्येव। तथा कृत्वोर्था अपि सु एवमेव कृत्वसुत्ये प्रत्ययाः सन्ति तेषां विषये तु मया चर्चा बहुधा कृता एव। तत्र संख्याया उत्पत्तिजन्ये तत्र कृत्वसुच् प्रत्यय क्रियते, परञ्च द्वित्रि चतुर्भ्यः सुच् प्रत्यय क्रियते, एकस्य च सकृत् आदेशः क्रियते इति तत्र, तत्रापि क्रिया एव आवश्यकी अस्ति। तदेव लिखितम् अस्ति एकः पाकः इत्यत्र एकस्य सकृच्य द्वौ पाकौ त्रयः चत्वारः इत्यत्र द्वित्रि चतुर्भ्यः सुच् पञ्च इत्यत्र कृत्वसुच् स्यात्। अत्र वदति अत्र एकः पाकः, पाक इत्यत्र जो पच धात्वर्थः अस्ति स प्रधानीभूतः नास्ति। तदा भवता इदानीम् उक्तं यत् क्वचित् यदि अप्रधानीभूता अपि क्रिया स्यात् तत्रापि अन्वया भवितुम् अर्हति। त एकः पाकः इत्यत्र पच इत्यत्र तु प्रधानीभूता क्रिया नास्ति, अप्रधानीभूता क्रिया अस्ति। तदा अत्रापि एक संख्यावाचक शब्दात् तत्र कृत्वसुच् प्रत्ययः स्यात्, एवं च एकस्य सकृत् आदेशः स्यात्। पुनश्च अग्रे वदति एवं द्वौ पाकौ, अत्रापि पाकौ इत्यत्र यो हि पच् स च गुणभूता क्रिया अस्ति, तिङन्तस्थलं नास्ति कृदन्तस्थलम् अस्ति, गुणभूता क्रिया अस्ति। तदा गुणभूतायां क्रियायामपि संख्यावाचकः यः शब्दः अस्ति तत्रापि कृत्वसुच् स्यात्, एवं च त्रयः चत्वारः इत्यादिषु अपि सुच् प्रत्ययः स्यादिति, पञ्च इत्यत्र कृत्वसुच् स्यादिति अभिप्रायः अस्ति। गौणभूता क्रिया सति अर्थात् गौणभूतायां क्रियां सत्यमपि अत्र कृत्वसुच् प्रत्ययो कुतो न भवति इति। तत्र वदति अयभो न चेष्टापत्तिः, यदि क्रियते चेत् तदा कुर्यात्, हानिर्नास्ति। परञ्च त्वया द्रष्टव्यं च ग्रन्थकारे ऋषिभिः आप्तपुरुषे किं कृतं तदपि द्रष्टव्यम्। तदा सूत्रकारैः आप्तैश्च तत्र दुर्वचने चि अत्र सुच् प्रत्ययः कृतः अस्ति। यदा आप्तपुरुषैः सुच् प्रत्ययः यत् यस्मिन् अर्थे क्रियते तस्मिन् अर्थे यदि क्रियते तदा अधिकं प्रामाणिकं स्यात्, गौणक्रियायामपि अन्वयः भवितुम् अर्हति। परञ्च ये आप्तपुरुषाः सन्ति अत एव अस्माभिः यदि कश्चन प्रयोगः क्रियते यद्यपि लोकसिद्धं भवत्यपि चेत् तदापि भवति अयभो भाष्ये अनविधानात्, भाष्ये अस्य अविधानं नास्ति अतः भवताम् अयं पन्था श्रेयः अस्ति। परञ्च भाष्ये अनविधानात्, भाष्ये अस्य अविधानं नास्ति अतः अस्माभिर्न ज्ञेयम्। भवतां कथनं सम्यग् अस्ति, अपाननीयं तु भवति, परञ्च पाणिनिना एतन्न स्वीकृतम् अतः न। अतः भवितुम् अर्हति गौणभूतायामपि क्रियायां, परञ्च शास्त्रकारे यद् आचरितं यद् दृष्टं तदेव अस्माभिः आचरितव्यं, तदेव वरम् इति दुर्वचनम् इत्यादि दर्शनात्। तत्र दुर्वचनम् इत्यत्र कृत्वा सुच् क्षम्यतां सुच् प्रत्ययः कृतः अस्ति द्वित्रिभ्यां चतुर्भ्यः सुच् इति सूत्रेण, अतः एतादृशेषु स्थलेषु सुच् प्रत्ययः कर्तव्यः। अतिप्रसङ्गस्तु अनविधाना न इह अतीन् नहि नहि वचि अन्तिपरः प्रयुज्यते इति वदति। अयि भो यत् तत्र ब्रूधातुः वर्तते तस्य प्रयोगः क्रियते, ब्रूधातुः यदा प्रयोगः क्रियते चेत् तदा तत्र प्रथमपुरुषस्य बहुवचने प्रयोगः न दृश्यते। यदि न दृश्यते, अहं कञ्चित् छात्रम् उक्तवान् अयि भो धातोः आत्मनेपदे
परस्मैपदे च रूपं लेख्यम्। तदा उभयपदिना धातुस्तु लिखितमेव या धातु परस्मैपदी आसीत् तस्यापि आत्मनेपदे रूपं लिखितम्। यतो हि रूप जानाति असौ स्मृतम् आसीत् बाधते बाधेते बाधन्ते बाधसे बाधेते बाधद्वे इति स्मृतम् आसीत्। अतः यः परस्मैपदी धातु आसीत् तत्रैव तत्रापि आत्मनेपदे इत्यस्य रूपं तेन कृतम् कृतं परञ्च तस्य प्रयोगः नासीत् परन्तु नियमः तेन ज्ञातम् आसीत् त आत्मने झ इति प्रत्येन कृता इति। यदा तदा लोकव्यवहारे दृश्यते यः बचि अन्ति परः नहि बचिरन्ति परः प्रयुज्यते त अभियुक्तस्य अयं व्यवहारः अस्ति यत् यद् भ्रू धातुः वर्तते तत्र यदि अन्ति परः न प्रयोगः क्रियते इति त अभियुक्तस्य व्यवहारः अस्माभिः द्रष्टव्यः। अत एव उच्यते केचित् तु इत्याभियुक्तोक्तरीत्या समाधेयम्। एतादृश स्थलेषु अस्माकम् आप्तपुरुषाः किं वदन्ति इत्यपि अस्माभिः स्मर्तव्यं ध्यातव्यं द्रष्टव्यम् इति। केचित् तु संख्याया क्रियाभ्या वृत्तिगणने कृत्वसुच् इत्यत्र क्रियाग्रहणं व्यर्थम् तस्या एव अभ्यावृत्तिसम्भवेन सामर्थ्या तल्लाभा। अत्र केचन वदन्ति एवो अत्र तु क्रियायाः यद् भवताम् क्रियायाम् अन्वयः क्रियते इत्यस्य आवश्यकता नास्ति यतोहि यदि अभ्यावृत्तिः क्रियते त अभ्यावृत्त्याः सम्भवेन स्वतः लाभः क्रियायाः स्यात् अतः क्रियायाः तत्र सम्बन्धः आवश्यकः नास्ति इति। तथा च साध्यमात्रस्वभाव क्रियालाभाय तदिति वाच्यम्। तदा वदति अयि भो तो साध्यमात्र क्रियायाः स्वभावम् अस्ति साध्यम्। यदि किमपि साध्यते चेत् तदा काचित् क्रिया करणीया एव अस्ति। अत एव तत्र भरतारिणा उक्तं सिद्धा साध्यम् इति यद् भवता उच्यते वस्तुतः क्रियापदेन साध्यत्वेनाभिधीयते साध्यत्वेनाभिधीयते साध्यरूपेण यत् किमपि भवत् तत् सर्वं क्रियापदेन अस्माभिः गृह्यते सिद्धा वा भवतु साध्या वा भवतु इति तथा विवेचनं न कर्तव्यम् इति। अत एव साध्यमात्रस्वभाव क्रियालाभाय तदिति वाच्यं। तदा उच्यते यद् किमपि साधनं साध्यते चेत् तदा क्रिया तु आवश्यकी अस्ति अतः स्वतः एव क्रिया आगमिष्यति तदर्थम् आयासः न कर्तव्यो भवति। न च पाकः इत्यादौ तादृशी इति नातिप्रसङ्गः दुर्वचनम् इति च द्विप्रयोगो दुर्वचनम् इति व्युत्पत्त्या दुर्वचने चेति ज्ञापकं वा आश्रित उत्पादनीयम् इत्याहु। वदति यथा पश्यतु यथा त्वया उक्तम् एकः पाकः एकः पाकः इत्यत्र वदति अयि भो अत्र पाकः इत्यत्र गौणभूता पच धातुः अस्ति तदा गण एकः पाकः एकस्य पुनः सकृत् तेन सकृत् पाकः प्रयोग वदति अस्तु भवितुम् अर्हति। परन्तु एतादृशेषु स्थलेषु ग्रन्थकारे शास्त्रकारे किं कृतम् इत्यपि भवद्भिः द्रष्टव्यम्। न च पाकः इत्यादौ तादृशी इति नाति प्रसङ्गः तत्र दोषः नास्ति परञ्च दुर्वचने चीति दुःप्रयोगो दुर्वचनम् इति व्युत्पत्त्या दुर्वचने चि सूत्रे दुःप्रयोगो दुर्वचनम् दुर्वचने चि इति ज्ञापकं वा इति आश्रित्य एतद् यद् ग्रन्थकारस्य वाक्यम् अस्ति सूत्रम् अस्ति अनुशासनम् अस्ति एतद् दृष्ट्वा एव अस्माभिः व्यवहर्तव्यम् इत्याहु। अन्त्यायं कारिका अस्ति ननु सिद्धान्ते बोधकतारूपा शक्तिः आख्यातशक्तिग्रहवतां बोधादावश्यकी इति धातोरेव भावना वाच्या नाख्यातस्य इति कथं निर्णयः। उच्यते अस्तु इदानीं तु एतत् प्रकरणं समाप्तिं याति तदा सिद्धान्तः कः पक्षः अस्ति इति भवद्भिः अन्ते वक्तव्यम्। तदा वदति ननु सिद्धान्ते बोधकतारूपासक्ति आख्यातशक्तिग्रहवतां
बोधाद आवश्यकी। अत्र बोधक्का रूपा जा शक्ति अस्ति आख्यात शक्ति ग्रहवताम, यह आख्याते शक्तिम स्वीकरोति, यह आख्याते शक्तिम स्वीकरोति, आख्याते नाम तिंगर्थे शक्तिम स्वीकरोति धातु शक्तिम। हाँ तदा यथा मीमांसा अस्ति तत्र तेषां तु भावना अस्ति तत्र प्रत्यर्थ तिगर्थ तेषां मते वदति अयो श्रूयता तेषां कृते तु आवश्यकी धातोरेव भावना वाच्या नाख्यातस्य तद्भवता उच्यते धातो एव भावना व्यापार अर्थ आख्यातस्य तु भावना अर्थ अस्त्येव नहि तदा कथम तयो संगमनम स्यात् इति सिद्धांत पक्षा भवद्वे वक्तव्यः। इदानीं सिद्धांतः उच्यते भेद्य भेदक संबंधोपाधि भेद निबंधनम साधुत्वं तदभावे बोधो नेह निवार्यते। भेद भेदक संबंधोपाधि भेद निबंधनम भेद्य भेद्यम नाम विशेषण भेद्यम सॉरी विशेष्य अभेदकम नाम विशेषण अतएव विशेषण विशेषेण बहुलम इति कर्मधारय सूत्र यद अस्ति तत्र विशेषण इत्यस्य भेदकम अभिशेषण इत्यस्य भेदकम और विशेषम इत्यस्य भेद्यम तदा उच्यते भेद्यम नाम विशेष्यम अभेदकम नाम तत्र विशेषणम् तत्र विशेष्य विशेषण भाव रूपः यः सम्बन्धः अस्ति स उपाधि भेद निबन्धनम् तत्र उपाधिना भेदः क्रियते सर्वत्र कश्चन विशेष्यः एव स्यात् असर्वत्र कश्चन विशेषणम् किमपि विशेषणम् एव स्यात् नायम् नियमः अथम कदाचित शब्द विशेष्य तदर्थो विशेषण कदाचित अर्थ विशेष्य शब्दो विशेषण त एष सिद्धांत पक्ष नास्ति यत् सर्वत्र अयमेव विशेष्य स्यात् इदमेव विशेषणम् स्यात् इसी सिद्धांत पक्ष नास्ति अतएव स्वं रूपं शब्दस्य शब्द संज्ञा इति सूत्र व्याख्यानावसरे उक्तम शब्दस्य स्वं रूपं संज्ञा शब्दशास्त्रे या ताम विना तशब्दः स्वरूपस्यापि बोधकं करोति अर्थस्यापि बोधनं करोति क्वचित् शब्दस्य विशेष्यता अक्वचित् अर्थस्य विशेष्यता यथा यदा अग्नेर ढक इति प्रयोग क्रियते तदा अग्नेर ढक इत्यादि शास्त्र विधान काले गुरुजी टाइम हो गया। हाँ हाँ बस हो गया समाप्ति काले अग्नेर ढक इत्यत्र ढक शास्त्रीय कार्य विधान काले अग्निपदेन तत्र अग्नि शब्दः विशेष्यः तदर्थः तत्र विशेषण गामान इत्यादो गो पदार्थ शासनादि मान तत्र भवति विशेष्य गो शब्द आन पूर्वी विशेषण गामुच्चार इत्यादौ गो शब्द विशेष्य शासनादि मत पदार्थ तत्र विशेषण अतः विशेष विशेषण भाव यो हि संबंध स उपाधिगत भिन्न भिन्न भवति कदाचित कस्य विशेषत्वं कदाचित कस्यचित् विशेषणत्वं भवति तसाधुत्वं एवमेव साधुत्वं अस्माभिः गृह्यते तद् अभावेपि बोधो नेह निवार्यते यदि परञ्च क्वचित् तथा न भवति यद् विशेष्यं तस्य विशेष मुख्यतया बोधो न भवति कदाचित् तस्य गौणरूपेणापि बोधः भवति तो बोधो न केनापि निवार्यते प्रसंग अस्ति धात्वर्थो व्यापार मुख्य भवत्येव धात्वर्थो व्यापार मुख्य भवत्येव
परंच यदि कदाचित् फलांशस्यापि प्राधान्यं स्यात् आपत्ति नास्ति। एवमेव धात्वर्थ भावनाया प्राधान्यम् अस्ति, परंच यदि मीमांसकै प्रत्यार्थस्य प्राधान्यं भावना रूपेण अंगीक्रियते हानिर्नास्ति तन्न त्यज्यते इति। तदेव साधुत्वं तदभावेपि यथा अस्माभिर्वैयाकरणे स्वीक्रियते धात्वर्थो व्यापार, तस्य यदि अभावः क्वचित् भवति आख्यातर्थस्य यदि भावना केनापि स्वीक्रियते हानिर्बोधा नेह निवार्यते तत्रापि बोधा केनापि निवार्यते इति। व्याख्यानमस्ति भेद्यं विशेषणं भेदकं विशेषणं तयोर्यः सम्बन्धः तस्य यो भेदः तन्निबन्धनं साधुत्वम्। एतादृशं यत्र ज्ञानं भवति तस्य साधुत्वम् अस्माभिः अङ्गीक्रियते। व्याकरणस्मृतिः अर्थ व्याकरणशास्त्रेण तत् अस्माभिः निर्णीयते यत् व्याकरणरीत्या यदि विशेष विशेषणस्य सङ्गतिः अस्ति तदा तद् अस्माभिः साधुत्वेन अङ्गीक्रियते इति। शब्दसाधुत्वपरा सर्वत्रैव अवच्छेदकतया कल्प्यमान धर्मस्य शक्तित्वं वदतां मीमांसकानामपि पुनः शक्तत्वं साधुत्वम् इति एकमेवेति तद्रीत्या विचारे साधुत्वरणीय। मीमांसक यदि शक्तत्वं साधुत्वम् अङ्गीक्रियते तत्रापि हानिर्नास्ति इति। अतः साधुत्वं भवेत्, शक्तत्वम् अस्ति अर्थबोधने शक्तः अस्ति चेत् साधुरेव अस्ति। अत एव अस्माभिरपि तत्र अर्थवत् सूत्रे लोके प्रयोगार्हत्वम् अर्थवत्त्वम् अपि सा अङ्गीकृतम् अस्ति, अतः नास्ति। अत अतिरिक्त एवं च अस्माभिः सर्वत्र साधुत्वं ज्ञेयं, तच्च साधुत्वम् इति अग्रे अस्ति। अत एव शास्त्र क्रियते, एते समापनं क्रियते। यदि शास्त्ररीत्या प्रयोगः क्रियते तद् फलाय भवति पुण्याय भवति। अत एव भगवता पतञ्जलिना भाष्यकारे उच्यते यत् समानायाम अर्थावगति शब्दैश्चाप शब्दैश्च, परञ्च शब्दैः यदि ज्ञानं क्रियते तद् अभ्युदयाय भवति तत्र धर्माय भवति। अतः शब्दैरेव अस्माभिः व्यवहर्तव्यं प्रयोक्तव्यम्, अर्थश्च ज्ञेया भवति इत्युक्त्वा ये अस्माकं सम्मुखे अन्ये विद्वांसः आचार्याः श्रोताः सन्ति ते सर्वे तत्र कार्तज्ञेन अभिनन्द्यन्ते यत् ते सर्वेपि मां श्रुतवन्तः, हृदयेन श्रुतवन्तः। परञ्च अस्मिन् समये सर्वेषां व्यस्तता भवत्येव, तथापि मयि यद् ज्ञानम् आसीत् तद् अल्पे समये मया भवद्भ्यः सर्वेभ्यः प्रदत्तम्। मम व्याख्याने ये गुणाः ते गुणाः भवद्भिर्ग्राह्या, ये अस्माकम् अगुणाः ते भवद्भिर्न ग्राह्या। यतो हि अस्माकं शास्त्रं वदति अस्माकं यानि सुचरितानि तानि त्वया सेवितव्यानि नो इतराणि। अतः अस्माकं ये गुणाः ते भवद्भिर्ग्राह्या, ये अगुणाः ते मयि एव त्यज्याः भवेयुः इत्युक्त्वा अहं भूषणसारप्रकरणस्य अत्रैव पूर्णतां करोमि इत्युक्त्वा अहं समापयामि। सर्वेभ्यः एकतन्त्रेण धन्यवादं वितीर्य अहं विरमामि। धन्यवादः। धन्यवादाः। वस्तुतः धन्यः वयम् आचार्यवर्याणां तादृशं विशिष्टं व्याख्यानं जातम्। अन्ते अयं सिद्धान्तः आगतः भवतु नाम मीमांसकानां तत्र व्याकरण आख्यातस्थले तत्र भावना स्वीकारः वैयाकरणानां च, अतः अस्माकं शास्त्ररीत्या तत्र सक्तत्वं साधुत्वं मन्यते। तर्हि वैयाकरणसिद्धान्तरीत्या एव अस्माकं यो बोधः सबोधः, अतः सिद्धान्ततया आचार्यैः सर्वं प्रतिपादितं। वस्तुतः वयं धन्याः, एवं च भवन्तः सर्वेपि अत्र आगत्य शास्त्रं श्रुतवन्तः। मन्ये विशालत्यागी तदर्थमेव अत्र आगतः अस्ति। एवम् अस्ति, श्रूयतां। प्रथमं तावत् इदानीं यो हि कार्यक्रमः तस्मिन् विषये किं वक्तव्यं, तदनन्तरम् अतः इदानीं सर्वेपि छात्राः प्रथमं तावत् यत्र यस्य कस्यापि कापि जिज्ञासा अस्ति अस्मिन् विषये भूषणसारविषये, सा च जिज्ञासा
तत्र लिखित्वा तै दातव्याः, यतो हि मया मम अंक दूरवाणी अपि वर्तते, ईमेल वर्तते, अतः इदानीम् अध्यापनं सर्वं जातं, भवद्भिः श्रुतं, तत्रापि यूट्यूब मध्ये सर्वं अस्त्येव, अतः तथा चिंता नास्ति, जिज्ञासायाः अवसरः नास्ति, परञ्च भवतां समेषाम् उपस्थितिः आसीत् एतादृशानां विद्वद्वर्याणां तत्र व्याख्यानं जातम् इति अस्माकं कृते सौभाग्यम्। अतः इदानीम् अस्माकम् आचार्याः अपि समागताः सन्ति, विष्णुकान्त पाण्डे महोदयः अत्रैव विराजन्ते, अत्र च अस्माकं उमेश नेपाल महोदयः अपि सन्ति। अन्ते अहं तावत् इदानीं समापन समारोहः मन्ये अपि भविष्यति, अत्रैव एतेषां विदुषां मध्ये भवतां समेषाम् अपि किमपि अत्र किं कस्तावद् अनुभवः सोपि वक्तव्येव, यतोहि तत्र दक्षिणभारतः भारतात् तत्र प्रिया वर्तते किं पद्मा राघवेन्द्र, एवं च बङ्गालतः प्रिया सिन्हा वर्तते, एवं च कश्चन छात्रः, भवतां या अनुभूति वर्तते सापि वक्तव्या। अतः अस्यां सभायाम् इदानीम् अस्माकम् उमेश नेपालमहोदयाः एवं च विष्णुकान्तपाण्डेमहोदयाः अध्यक्षत्वेन एव अस्माकं प्रोफेसर् श्रीधरमहाशयाः अपि सन्त्येव, एतेषां समक्षम् अयं समापनकार्यक्रमः भविष्यति, यत्र भवतां समेषां का कीदृशी अनुभूति आसीत् प्रथमं भवद्भिः तत्र वक्तव्या, परञ्च अहं स्वस्य कृतेपि तावत् पञ्चनिमेषात्मकः समयः अस्मभ्यं यदि दीयते चेत् तर्हि अहं वरं मन्ये, यतोहि सम्पूर्णस्यापि धात्वर्थप्रकरणस्य यो हि सारांशः स केवलं झटिति एव अहं वक्तुम् इहे, यतोहि तत्र इदानीं पर्यन्तं यत्किमपि भवद्भिः श्रुतं तत्र एकतन्त्रेण यदि दशात्मके क्षणे यदि तस्य अभ्यासः सारांशरूपेण स्यात् तर्हि तत्र भाषणं न भविष्यति, केवलं सम्पूर्णस्य परीक्षादृष्ट्या यो हि अस्माकम् अस्य ग्रन्थस्य सारांशः स प्रथमम् अहं भवतां समक्षं वक्तुम् इच्छामि, तदनन्तरं यदि भवताम् अनुमतिः स्यात् तदा एव अहं प्रयतिष्ये। अतः अस्माकं नेपालमहोदयः सन्ति एव, अतः इतः ते गतवन्तः मन्ये। हा अस्तु, अस्माकं विश्वकान्त पाण्डे महोदयाः सन्ति, अरे झटिति एव तावत् अहं वच्मि सम्पूर्णस्यापि अस्य धात्वर्थप्रकरणस्य सारांशः। तत्र फलव्यापारयो धातुः इत्यादि कारिकया फलनिष्ठवाच्यतानिरूपितवाचकतावान् व्यापारनिष्ठवाच्यतानिरूपितवाचकतावान् च धातुः, फलव्यापारयोः इत्यत्र उभयपदार्थप्रधानस्य इतरेतरद्वन्द्वनिर्देशात् एकवृन्तगतफलद्वयन्यायेन फले व्यापारे च खण्डशः धातोः एकैव शक्तिरिति कौण्डभट्टः, फलावच्छिन्ने व्यापारे व्यापारावच्छिन्ने च फले धातोः शक्तिद्वयम् इति नव्याः नागेशभट्टादयः स्वीकुर्वन्ति। आश्रये तु तिङ्स्मृताः इत्यनेन प्रत्यासत्या फलव्यापारयोः आश्रये फलव्यापारनिष्ठवाच्यतानिरूपितवाचकतावन्तः तिङ् इति, यद्यपि कर्तृकर्मसङ्ख्याकालरूपाः तिङश्चत्वारो अर्थाः शाब्दिकमते स्वीकृताः सन्ति, तथापि सङ्ख्याकालयोः तिङर्थत्वे नास्ति केषामपि विवादः, तस्मात् नात्र कारिकायां विविच्य विषयत्वेन कौण्डभट्टेनोपस्थापितम्। एवं फलस्य व्यापारस्य च वाचको धातुः, कर्तृकर्मसङ्ख्याकालाञ्च कालानाञ्च वाचकः तिङ् इति, फले प्रधानं व्यापारः इति कारिकायाः उत्तरार्धेन फलव्यापारयोर्मध्ये व्यापारः प्रधानं, वस्तुतस्तु फलपदं फलविशेष फलविषयकबोधपरं, तेन फलविषयकबोधे व्यापारः प्रधानं, प्राधान्यञ्च प्रत्यासत्ता सत्या फलनिरूपितमेव। अत्रायं विशेषः
फलं व्यापारेण उत्पद्यते अतः फलं व्यापारजन्यं भवति व्यापारश्च जनकः तस्मात् वाक्यार्थबोधे व्यापारः प्रधानं भवति फलञ्च विशेषणं कारिकायां फलं न लौकिकं विवक्षितमस्ति अपितु तदभिन्नं पारिभाषिकं तच्च धात्वर्थजन्यत्वे सति धातुजन्योपस्थितीय विशेषताश्रयत्वं व्यापारस्तु भावनाविधा साध्यत्वेनावधीयमाना क्रिया अर्थात् साध्यरूपेण प्रतीयमाना क्रिया धात्वर्थव्यापारः साध्यत्वप्रतीति साध्यत्व भावनाविधा व्यापारस्तु भावनाविधा साध्यत्वेनावधीयमाना क्रिया अर्थात् साध्यरूपेण प्रतीयमाना क्रिया साध्यत्वप्रकारकप्रतीतिविषयरूपा साध्यत्वेन अविधानायां क्रियायां वाक्यपदीयस्येयं कारिकाप्रमाणं यथा यावत् सिद्धमसिद्धं वा साध्यत्वेनावधीयते आश्रितक्रमरूपत्वात् सा क्रियेत्यभिधीयते क्रियायाः साध्यत्वेनाविधाने प्रमाणं पचति पाकः करोति कृतीत्यादौ धात्वर्थावगमाविशेषेऽपि क्रियान्तराकाङ्क्षानाकाङ्क्षयोर्दर्शनमेव एवम् अयं व्यापारः भूत्कारत्व अधसन्तापनत्व यत्नत्वादि तत्तद्रूपेण वाच्यः प्रमाणं चात्र पचतीत्यादौ तत्तत्प्रकारकबोधानुभवः व्यापारस्य भूत्कारत्वादि तत्तद्धर्मावच्छिन्ने शक्तिस्वीकारे न नानार्थतापत्तिः संख्या तदादिन्यायेन बुद्धिविशेषादेः शक्यतावच्छेदकानुगमकस्य सत्त्वात् तस्य अवच्छेदकबुद्धिविशेषैक्यमादाय आख्याते क्रियायाः एकत्वव्यवस्था प्रमाणञ्चात्र वाक्यपदीयकारिकैव तदयथा गुणभूतैरवयवैः समूहक्रमजन्मनां बुद्ध्या प्रकल्पिता भेदः क्रियेति व्यपदिश्यते कर्तृकर्मणोः आख्यातार्थत्वे प्रमाणं प्रतीतिरेव किञ्चात्र लःकर्मणि च भावे चाकर्मकेभ्यः इति पाणिनेः अनुशासनमपि प्रमाणं तथा च अनेन सूत्रेण सकर्मकधातुभ्यः कर्तरि कर्मणि च अकर्मकधातुभ्यः भावे कर्तृचलकाराणां विधानात् कर्ता कर्म चेति आख्यातार्थः स्पष्ट एवेति आख्यातस्य तिङः कर्ता कर्मसंख्या कालाश्चेति चत्वारो अर्थाः तत्र फलस्य अनुकूलतासम्बन्धेन व्यापारे अन्वयः तिङर्थेषु कर्मणो अन्वयः फले अर्थात् कर्मफलस्य विशेषणं कालस्य व्यापारे विशेषणं भवति तिङर्थसंख्या कर्तृप्रत्ययस्थले कर्तुः कर्मप्रत्ययस्थले च कर्मणोर्विशेषणं भवति समानप्रत्ययोपस्थापितत्वात् एवं तिङा उपस्थापितया संख्यया सह यस्य कर्तुः कर्मणोर्वा उपस्थिति प्रत्यासत्या तत्रैव संख्यायाः अन्वयो भवतीति बोध्यम् एवं वैयाकरणानां मते आख्यातार्थसंख्याप्रकारकबोधं प्रति आख्यातजन्यकर्तृकर्मोपस्थितिर्हेतु इति कार्यकारणभावः आख्यातार्थकालः व्यापारे विशेषणं पचतीत्यादौ वर्तमाने लटिति सूत्रेण लट् विधीयते तत्र धातोः इत्यस्य अधिकारात् धातोरिति पदम् उपतिष्ठते तच्च धातुपदं धात्वर्थम् उपस्थापयत् धात्वर्थेऽपि फलावेक्षया व्यापारस्य प्राधान्यात् व्यापारमेव ग्राह्यति तत्र कालस्य अन्वयो भवति समानप्रत्ययोपातत्वात् संख्यावत् कर्तृकर्मणोर्विशेषणं कालस्य न स्वीक्रियते अतीतभावनाके कर्तरि पचतीत्यापत्तेः अपाक्षीत् इत्यनापत्तेश्च तथा हि कालस्य कर्तरि अन्वये यस्य कर्तुः क्रिया परिसमाप्ता तदानीमपि कर्तुर्विद्यमानत्वात् अपाक्षीत् इत्यस्य स्थाने पचतीत्यापत्तिः स्यात् एवं पाकानारम्भदशायामपि कर्तुः सत्त्वात् पक्षति इत्यस्य स्थाने पचतीत्यापत्तिः एवमेव फलेऽपि अन्वये फलानुत्पत्तिदशायां व्यापारस्य विद्यमानत्वेऽपि पचतीति प्रयोगानापत्तिः पक्षतीति प्रयोगापत्तिश्च स्यात् इत्थं धात्वर्था भावना एव प्रधानं कर्तृकर्मादिरूपः तिङ्गर्थो विशेषणमिति बोध्यं व्यापारस्य प्राधान्ये प्रकृतप्रत्यार्थयो प्रत्यार्थस्य प्राधान्यमिति न्यायविरोधो नासङ्ख्यः भावप्रधानमाख्यातं सत्त्वप्रधानानि नामानि इति निरुक्तभाष्यात् भूवादिसूत्रस्थक्रियाप्राधान्यबोधकभाष्याच्च धात्वर्थभावना प्राधान्यम् अध्यवशीयते आख्यातस्य कर्ता कर्म इत्यर्थेऽपि पचतीत्यादौ कर्तृमातृबोध इव कर्मात्रस्य बोधो न भवति यतो हि तङ्यक्चिनादयः प्रत्ययाः धात्वर्थयोः फलव्यापारयोः मध्ये फले आश्रयस्य तिङर्थस्य कर्मणः पृथक् उपस्थितयोः पदार्थयोः शाब्दबोधविषयीभूतं सम्बन्धं द्योतयन्ति एतेन फलविषयकबोधे कर्मरूपाश्रयं फलं द्योतयन्ति एवं व्यापारविषये मुख्यतया बोधे शप शनं श्यन शिना इत्यादयो विकरणाः व्यापारे आश्रयान्वयं द्योतयन्ति
अतः तंगादयः कर्मद्योतकाः प्रत्ययः सवादयस्तु कर्तृद्योतकाः प्रत्ययः सन्ति तस्मात् पच्यते इत्यादौ न कर्तृबोधापत्ति न वा पचति इत्यत्र कर्मबोधापत्तिर्भवति। यकचिणादिसत्त्वे प्रायः तिङा फलाश्रयो द्योत्यते शबादिसत्त्वे व्यापाराश्रयः कर्ता द्योत्यते इति सामान्य नियमो वर्तते। अतः विशेष नियम दशायां कर्मकर्तृविषयादौ अर्थात् पच्यते ओदनः स्वयमेव इत्यादि स्थले यथा योग्य विधायकेन शास्त्रेण शास्त्रानुसारी अर्थद्योतकत्वं बोध्यम् एवं सकर्मकधातु समभिव्याहृत भावसाधारण विधिविधेय चिणयगादि कर्मद्योतकत्वं इति तात्पर्यम्। फलव्यापारयोः वाचको धातु इति वैयाकरणसिद्धान्ते कोऽयं व्यापार इति जिज्ञासायाम् एतद् बोध्यं यत् व्यापारः भावना उत्पादना क्रिया इति सर्वेऽपि पर्यायवाचिनः पचति इत्यस्य पाकम् उत्पादयति पाकानुकूला भावना क्रिया तादृशी उत्पादना अव्यवशैथिल्यजनको व्यापारः इत्यादि विवरणात् विव्रीयमानेन पचति इत्यनेनापि व्यापारबोधकेन भवितव्यम्। एवं तुल्यन्यायेन भावना उत्पादना क्रिया व्यापारश्चेति एकस्यैव पदार्थस्य नामानि सन्ति अतो व्यापारो धातुरेव अर्थः। व्यापारो भावना इत्यादि कारिकायां यत्नार्थभिन्नानामपि फुत्कारादीनां फुत्कारत्वादिधर्मेण वाच्यतां ध्वनयितुं व्यापारपदं प्रदत्तम् अस्ति। शाब्दिकमते गौरवापत्या कृतित्वं शक्यतावच्छेदकम् अनुगतमेव स्वीकर्तव्यम् इति नैयायिकमतं न युक्तं वर्तते। यतो हि नैयायिकमतेऽपि अर्थात् व्यापारे लक्षणेति स्वीकारेऽपि लक्षितावच्छेदकं फुत्कारत्वादिव्यापारत्वमेव भविष्यति। यत् वैयाकरणमते शक्यतावच्छेदकम् अस्ति तच्च उभयपक्षे फूत्कारत्वाद्यनेकगुणभूतानां धर्माणां सत्त्वात् गौरवं तथैव अस्ति। अतः शक्यतावच्छेदकत्वं लघुधर्मे लक्षितावच्छेदकं च तु गुरुधर्मे तत्र इत्यत्र एकपक्षपातनियुक्तिर्नास्ति। किञ्च भावनायाम् अवाच्यत्वे घटं भावयति इत्यत्रैव घटो भवति इत्यत्रापि द्वितीयापत्तिर्भवति। अपि च सकर्मकत्वाकर्मकत्वविभागः उच्छिन्नो भवति। किञ्च फलव्यापारयो धात्वर्थता स्वीकारादेव उत्पत्तिरूपफलसहितो यत्नादिस्तदनुकूलो व्यापारस्य क्रियधातुरर्थः अन्यथा यतिवत् क्रियोऽपि अकर्मकता स्यात्। ज्ञायते घटः स्वयमेव ग्रामो गम्यते स्वयमेव इत्यादौ तु कर्मद्भावो न भवति यतो हि निर्वर्त्यविकार्यप्राप्यरूपेषु कर्मसु निर्वर्त्यविकारयोरेव कर्मबद्भावः न तु प्राप्ये कर्मणि। तस्मात् अत्र प्राप्यकर्मणः सत्त्वात् न कर्मबद्भाव इति। अतः घटं करोति सोऽवं शृणोति इत्यादौ निर्वर्त्ये विकार्ये च भवति ज्ञायते घटः स्वयमेव इत्यादौ च न भवति। एवं भाष्यादि प्रामाण्येन धातोः फलव्यापारवाचकत्वं स्वीकार्यम्। फलव्यापारयोर्वाचको धातुः तत्र धात्वर्थो व्यापारः इति वैयाकरणमतं साधयन् प्रमाणमुपस्थापयति यत् पचति इत्यस्य पाकं करोति इति विवरणेनापि न तु न आख्यातवाच्यो व्यापारः इति सिद्ध्यति। मीमांसकरीत्या धातुयुक्ताख्यातार्थफलव्यधिकरणवाचकत्वं सकर्मकत्वम् आख्यातार्थव्यापाराश्रयत्वञ्च कर्तृत्वम् इति लक्षणमपि न युक्तम्। यतो हि पक्वान् कृतवान् पाकम् इत्यत्र कृतविषये अपि कर्तुव्यापारस्य च प्रतीतिः दृश्यते न तु पचति पाकं करोति इति तिङ्गसत्त्व एवेति। करोति इति धातोरेव व्याख्यानं न तिङ्गां तस्मात् धात्वर्थ एव व्यापार इति। किञ्च फलमात्रं धात्वर्थ इति स्वीकृते गमधातोः फलसंयोगः तस्याश्रयो ग्रामः तेन ग्रामो गमनमान् इत्यनिष्टप्रयोगापत्तिः भविष्यति। प्रकृतप्रत्यार्थयो प्रत्यार्थस्य प्राधान्यम् इति न्याय्येनापि न व्यापारः तिङ्गर्थिति वक्तुं शक्यते। यतोहि तस्य न्यायस्य यः प्रधानं सप्रत्यार्थः यः प्रत्यार्थः सप्रधानं वा इति नार्थः। तथा स्वीकारे अजा अश्वाछागी इत्यादौ अजाश्वछागाः प्रकृत्यर्थाः प्रधानानि न स्युः। किन्तु अत्र स्त्रित्वरूपो द्योत्यः टवादि प्रत्यार्थप्रधानं न भवति अपि तु प्रकृत्यर्थ एव अतो न्यायोऽयं व्यविचरितो वर्तते। अतः बोधानुसारि व्युत्पत्तिं स्वीकृत्य प्राचीनैः उक्तं प्रधानं प्रत्यार्थ इति वचनं भगवता पाणिनिना खण्डितम्। व्यापारस्य धातुवाच्ये अन्यदपि प्रमाणं वर्तते यत् कृत्प्रत्ययेष्वपि कर्मादौ कार्यं करणीयम् इत्यत्र तयोरेव कृत्यक्तखलर्था इत्यनेन कर्मणि नियमात् रिहलोर्न्यत इत्यातव्यतव्यानीरः इत्यनेन तयोरेवेति नियमेन न्यत् अनीयर च प्रत्ययो वर्तते। यावद्धात्वर्थो न व्यापारः तावत् कर्मणि अर्थे ण्यादयः प्रत्ययः न भविष्यन्ति यतो हि क्रियां विना क्रियान्वित्वरूपं कारकत्वं न सम्भवति।
तस्माद् धातूनां क्रियावाचकत्वम् आवश्यकं वर्तते। किञ्च भावनायाः व्यापारस्य वा तिङर्थत्व स्वीकारे यथा भावयति घटम् इति भवति तथा घटम् भवति इत्यस्यापि आपत्तिर्भविष्यति। मण्डनमिश्रमतानुयायिनां मते क्रियते इति व्युत्पत्त्या क्रियाशब्दमेव फलमेव सिद्ध्यति। न वैयाकरणमताभिमतो व्यापारः सव्यापार आख्यातार्थ एव इत्यपि न वक्तुं युक्तम्। यतो हि यदि क्रियात्वं धात्वर्थरूपं फलमेव धातुत्वं च क्रियार्थरूपं तदा अन्योन्याश्रयदोषः स्यात्। अतः भाष्य वाक्यपदीयादिग्रन्थे प्रतिपादितः एव व्यापारः स्वीक्रियते। एतेन क्रियावाचकत्वे सति गणपटितत्वं धातुत्वम् इत्येव लक्षणम् उचितम्। अस्त्यादौ अपि भावनायाः प्रतीतिर्भवत्येव तथा हि स गतो ततो गतो न वा इति प्रश्ने महता यत्नेन तिष्ठतीति प्रयोगे सत्तारूपं यत्फलं तदनुकूला भावनायाः बोधो जायतेव। एवं तत्र आत्मधारणानुकूलक्रियारूपा उत्पत्त्यनुकूलव्यापाररूपा स्वरूपधारणानुकूला वा भावना वर्ततेव। तस्मात् सर्वप्रमाणेनापि व्यापारः एव धात्वर्थो न तु तिङर्थ इति। वैयाकरणमते पाकः इत्यादौ पचधातोः असत्त्वभूतायाः क्रियायाः बोधकत्वस्य स्वीकारे न कश्चन दोषः न च कृतभिदो भावो द्रव्यवत् प्रकाशति इति भाष्यकथनस्य विरोधापत्तिर्भवति। यथो हि आख्यातशब्दे अर्थात् तिङन्तद्वये घटिते पश्य मृगो धावति इत्यादि वाक्ये पश्यति भागे भागेन साध्यरूपतायाः धावतीति भागेन च साधनरूपतायाः बोधो भवति। एवमेव कृदन्तस्थले पाकः इत्यादौ भावनायां प्रकृत्या साधुरूपतायाः प्रत्ययेन च साधनरूपतायाः प्रतीतौ न कश्चन विरोधः। प्रमाणं हि अत्र ओदनस्य पाकः इत्यत्र कर्मणि षष्ठी। यतो हि साध्यस्वभावक्रियायोगे एव कर्मत्वादीनां विधानात् तथा अप्रतीतौ कर्मत्वस्य अभावात् षष्ठ्या अनुपपत्तिः स्यात्। एवं च एतादृश अनुपपत्तिरेव पाकः इत्यत्रापि धातोः साध्यत्वेन क्रियाबोधकत्वे प्रमाणम्। पाकः इत्यादौ साध्यक्रियायाः प्रतीतौ एव करणादीनाम् अन्वये काष्ठैः पाकः इत्यादि प्रयोगस्य इष्टत्वं बोध्यते। अतः तिङ्गस्थल इव घयाद्यन्तस्थलेऽपि कारकस्य योगः अवश्यम् अभ्युपेयो भवति। पाकादिशब्दे साध्यत्वेन प्रतीयमाना क्रिया धातुरूपनिमित्तका तस्याः क्रियाय च यः सिद्धभावः स घयादनिमित्तकः। पाको अभवत् भविष्यति नश्यति नष्टः नङ्क्षति वा इति क्रियान्तरस्य आकाङ्क्षायाः दर्शनमेवात्र सिद्धभावे प्रमाणम्। कारकानां साध्यभावनान्वये प्रमाणं वर्तते। तथा हि सम्बोधनविहितं प्रथमान्तं पदं कृत्वोऽर्थः कारकं प्रथमोऽवति असमस्तनये यस्य भावेन च यस्य च भावेन इत्युपादाय विहितं षष्ठीद्वयं षष्ठी चानादरी इति सूत्रविहिता षष्ठी येषाम् अष्टानां क्रियया एव साध्यस्वभावक्रिया एव साधुत्वबोधनं। क्रियायाः अध्याहारं विनैव अर्थबोधं स्वीकुर्वतां नैयायिकादीनां मतं न समीचीनं। कारकस्थक्रियायाम् अन्वयम् अकृत्वा नयादिस्वर्थेषु अन्वये पाणिनेः नियमस्य अनुपपत्तेः। कृतपूर्वीकटम् इत्यत्र गुणभूतायामपि क्रियायाम् अन्वयो भवति। यथा गुणीभूता क्रिया ग्रामादिकर्मभिः सम्बध्यते तथैव अत्रापि क्रीधात्वर्थो व्यापारः सिद्धावस्थापन्नं कर्तार्थभावं प्रति विशेषणं सद् इन्यादीनाम् अर्थभूतकर्त्रादिभिः सम्बध्यते। न चापि एतेन पदार्थापदार्थे नान्वेति न तु पदार्थैकदेशे नीति न्यायविरोधापत्तिः। नित्यसाकाङ्क्षेषु पदेषु पदार्थैकदेशेऽपि अन्वयो भवति। तस्मात् अत्रापि सम्बन्धिशब्दः सापेक्ष इति पक्षे चैत्रस्य नप्ता इत्यादौ स्वजन्यत्वे समुदायेन सम्बन्धिति पक्षे स्वजन्यजन्यपुंस्तसम्बन्धेन परम्परया नप्तरि अन्वयः। एवमेव भुक्त्वा पाकः अत्रापि क्वार्थभावनायास्तत्रैव अन्वयः। न चापि एतेन एकः पाकः द्वौ पाकौ इत्यादौ कृत्वर्थप्रत्यापत्तिरूपः अतिप्रसङ्गोऽपि तथाविधानस्य समाश्रयत्वात् समाश्रय नानृतं वदेत् इत्यत अनृतवचननिषेधस्य भावनायां गुणीभूतेन कर्त्रा असम्बन्धात् कृत्वर्थता सङ्गता अथवा दीक्षितसर्वपुरुषद्वारा सा आख्यातशक्तिग्रहवतां बोधजनकताशक्तेः आवश्यकत्वेऽपि साधुत्वाभावादपि वाक्यार्थबोधे न क्षतिः। आख्यातस्य भावनायाम् असामर्थ्येऽपि अपभ्रंशवत् बोधो जायतां न तेन इष्टहानि प्रसङ्गः। एवं साध्यरूपो भावनाविधो व्यापारो धात्वर्थ एव वैयाकरणानां सिद्धान्तः सर्वसम्मतः इति सर्वेषां वैयाकरणदार्शनिकानां सिद्धान्त इति अभ्युपेयम्। बस ये हो गया। मैंने आपका समय इसलिए लिया कि
अब आपको संपूर्ण चीजें यदि देखने को नहीं मिले और परीक्षा की तैयारी के लिए पूरा धात्वर्थ प्रकरण को एक साथ रखें तो आप देख सकते हैं। अतः भवन्तः एतावत् सर्वं भवद्भिः श्रुतं तदर्थमपि अहं स्वात्मानं धन्यं मन्ये। इदानीं निवेद्यन्ते अस्माकं सर्वप्रथमं तत्र दक्षिणभारतः पद्मा, सा स्वकीयाम् अनुभूतिम् अत्र किमपि कथयिष्यति। प्रथमं तावत् पद्मा। अस्तु आचार्य, प्रथमं सर्वान् अपि आचार्यान् अहं प्रणमामि। अनेके धन्यवादाः, अति समीचीनम् आसीत्। अयं ग्रन्थः वस्तुतः क्लिष्टकरः ग्रन्थः इति कारणादेव अत्र अहम् आगतवती। सर्वत्र सर्वेषां कक्षायां सर्वासां कक्षायाम् अपि सारांशः बहु समीचीनतया उक्तवन्तः आचार्याः। शास्त्रपद्धत्या अपि सर्वे अपि पठितवन्तः। मम एका एव प्रार्थना अस्ति, कृपया अस्मान् अग्रे एवमेव नयन्तु इति मम प्रार्थना। तावदेव, धन्यवादाः। अस्तु, धन्यवादः। प्रिया सिन्हा बङ्गालतः एव मन्ये, पश्चिम बङ्गालतः इयं वर्तते, अस्ति क्या? अस्तु आचार्यः। अत्र अंशग्रहणं कृत्वा अहं समृद्धा अस्मि। सर्वेषां गुरुचरणानाम् उद्दिश्य अहं प्रणामं निवेदयामि। अत्र विशिष्ट अध्यापकाः सन्ति, अस्माकं कृते यादृशी व्याख्याः कृता ते बहु समीचीनं वर्तते। अतः मम एका प्रार्थना पुनरपि, यदि सम्भवेत् तर्हि अस्माकं कृते एतादृशी कार्यक्रमः पुनः आयोजनं करोतु इति प्रार्थयामि। साधु साधु साधु। अश्विनी अश्विनी, त्वयापि किमपि वक्तव्यम्? उपस्थान गुरुं प्रणम्य, नहि ज्ञानेन सदृशं पवित्रमिह विद्यते। नूनमत्र ज्ञानगङ्गया वयं पूताः पवित्राः सञ्जाताः, तथा च नैक संशयग्रन्थ संशयरूपी ग्रन्थयः बोधभिः गुरुभिः अत्र अपाकृताः, तेन वयं लाभान्विताः सञ्जाताः। नूनं विश्वविद्यालयैः एतादृशाः कार्यक्रमाः अग्रे विचालयिष्यते, तथा इति आशया अहम् इति अहम् आशान्वितोऽस्मि। तथा च यो हि प्रयासः कृतः गुरुभिः तथा च यो हि ज्ञानम् अस्माभिः कृतम् अस्माभिः कृते प्रदत्तं, तत्कृते अहं धन्यवादं तथा च प्रणमाञ्जलिं च अहं समर्पयामि इत्युक्त्वा अहं विरमामि। नरेश सिंह, नरेश सिंह, नरेश अस्ति चेत्। सर्वे प्रणम्यन्ते। इमां अस्यां कार्यशालायां भागं गृहीत्वा अहम् आत्मानं धन्यं मन्ये। अत्र अस्माभिः पठितं यत् परम्परया कथं शास्त्रम् अध्येतव्यं, प्रारम्भतया एव अत्र गुरुभिः बहु सम्यक् प्रकारेण अध्यापितम्। अस्य भूषणसारस्य ग्रन्थस्य धात्वर्थप्रकरणं पठित्वा वयम् आनन्दिताः स्म। अयं ग्रन्थः अत्यन्तं क्लिष्टतरः ग्रन्थः वर्तते। इतोपि एतादृशाः कार्यक्रमाः अस्माकं विश्वविद्यालयेन सञ्चालयिष्यन्ते। अहम् एकां प्रार्थनां करोमि यत् महाभाष्यस्य अपि पाठनम् अग्रे भवेत्, पुनश्च अन्ये अपि ये ग्रन्थाः सन्ति तेषामपि पाठनं यत् प्लेट्फार्म् वर्तते अनेन माध्यमेन शक्यते। विश्वविद्यालये आगमनं सर्वेषां कृते शक्यं नास्ति, यदि अनेन माध्यमेनैव अग्रे कार्यक्रमाः प्रचालयिष्यन्ते चेत् सर्वे अपि लाभान्विताः भवन्ति। पुनश्च यूट्यूब् मध्ये अयं कार्यक्रमः प्रतिदिनं प्रचाल्यते, तेन माध्यमेन अपि अनन्तरं छात्राः वा वयं शोधार्थिनः द्रष्टुं शक्नुमः। अयं यः कार्यक्रमः वर्तते यः दीर्घकालिकः कार्यक्रमः वर्तते, अनेन माध्यमेन वयम् अग्रे अपि एतान् व्याख्यानानि सन्ति तानि व्याख्यानानि श्रुत्वा अग्रे अपि वयं पठितुं शक्नुमः। अस्माकं विश्वविद्यालयः इमं कार्यक्रमं सञ्चालितवान्, तदर्थम् अस्मदीयाः गुरवः प्रणम्यन्ते। अन्ये च ये गुरवः बहिस्तात् आगत्य अस्मान् अध्यापितवन्तः, तदर्थं सर्वे गुरवः मया प्रणम्यन्ते नम्यन्ते च, धन्यवादः। अस्तु, संस्कृतब्रह्माण्डं क्षणद्वयेन किमपि वक्तव्यं चेत् वदतु।
सर्वे आचार्याः प्रणम्यन्ते। अस्माकं महत् सौभाग्यं यतोहि एतादृशः कठिनग्रन्थः सरलतया गृहे एव अध्यापनम् एतादृशस्य कठिनग्रन्थस्य गृहे एव अध्यापनं जातं। यद्यपि वेबिनार् मध्ये अनेके कार्यक्रमाः प्रचाल्यन्ते किन्तु तेषु कार्यक्रमेषु अयं कार्यक्रमः अन्यतमः वर्तते। एतादृशः कार्यक्रमः कोऽपि मन्ये नासीत् इदानीं यावत्। तत्र आचार्याः सर्वे श्री गणेश्वरझामहोदयाः एवं श्री ओझामहोदयाः श्री विष्णुकान्त पाण्डे महोदयाः श्री महोदयाः सर्वे गुरुचरणाः अस्मान् पाठितवन्तः निश्चयमेव। एतेषां पार्श्वे वयं शयनं कृत्वा आत्मानं धन्यं मन्यामहे। तथा च एतेषां समेषां चरणकमलयोः साष्टाङ्गप्रणामाः निवेद्यन्ते। तथा च एते आचार्याः प्रार्थ्यन्ते यत् अग्रेपि एतादृशान् ग्रन्थान् अस्मान् पाठयेयुः इति। अस्तु धन्यवादः। इदानीम् अस्य कार्यक्रमस्य परामर्शकाः अस्माकम् उमेश नेपालमहोदयाः सन्ति। ततः प्राक् विष्णुकान्त पाण्डे महोदयाः अत्र अस्मान् पाठितवन्तः एवं च अध्यक्षाः अपि सन्ति। आचार्य विष्णुकान्त महोदयानेव अहम् अनुरुन्धे यत् क्षणद्वयेन किमपि तावत् आशीर्वादः छात्रेभ्यः तावत् तैः प्रदीयति। आचार्य विष्णुकान्त पाण्डे महोदय। आमाम् आवश्यकता नास्ति तथापि नमामि आदरणीयाः आचार्य श्रीधरमिश्र महोदयाः, आचार्याः राजधरमिश्र महोदयाः, आचार्याः उमेश नेपाल महोदयाः, प्रियांशः छात्राः। इदं यत् प्रकरणम् अस्ति धात्वर्थ प्रकरणम् अतीव क्लिष्टं प्रकरणं वर्तते। तथापि अस्य अध्ययनं जातं तदर्थम् आचार्याः राजधरमिश्रमहोदयाः विशेषतः एते धन्यवादाराः वर्तन्ते। यतोहि एतादृशं प्रकरणम् एभिः स्वीकृतं यच्च प्रकरणम् अतीव क्लिष्टकरं प्रकरणं वर्तते मन्ये। तथा च विशेषतः आचार्या श्रीधरमिश्रमहोदयाः अपि धन्यवादाराः वर्तन्ते। कथमिति चेत् यतोहि अवशिष्टाः ये अंशाः आसन् तान् सर्वान् अंशान् एते सम्यक् पाठितवन्तः। अतः एतेषां चरणयोः अपि मम प्रणामः स्यात्। अस्मिन् अवसरे किं वा वक्तव्यम्, अत्र सर्वान् प्रणम्य किञ्चिदेव वक्तुम् इच्छामि। तत्र एवमपि यद्यपि श्रीधर आचार्य श्रीधर मिश्रमहोदयैः सम्यक् पाठितं, तथापि किञ्चित् अहमपि अत्र योजयितुम् इच्छामि। यदि पक्षेपि वत्यर्थः कारकञ्च न्यायादिषु इत्यत्र ये नैयायिकाः वर्तन्ते तेषां मते किं भवति, नैयायिकानां मते वत्यर्थस् महान् असवत् इत्यत्र यः भवति प्रत्ययः वत्यर्थस्य सादृश्यस्य पर्वते अन्वयो भवति, क्रियायाम् अन्वयं तेन स्वीकुर्वन्ति नैयायिकाः। वैयाकरणाः ये वर्तन्ते ते क्रियायाम् एव अन्वयं स्वीकुर्वन्ति। कथं स्वीकुर्वन्ति, ते अस्मात् कारणात् स्वीकुर्वन्ति यतोहि तत्रापि प्रामाण्यमस्ति। किं प्रामाण्यं, तेन तुल्यं क्रिया चेत् वतिः, क्रियायाः तुल्यत्वमादाय एव वतिः प्रत्ययः जायते। अस्मात् कारणात् नैयायिकं प्रति वदति वैयाकरणः, अयि भो नैयायिकाः यदि भवन्तः अत्र क्रियां तेन तुल्यं क्रिया चेत् वतिः इति शास्त्रम् अस्वीकृत्वा क्रियायाम् अन्वयं न स्वीकुर्वन्ति तर्हि स्पृहे रिप्सितः इति सूत्रप्रामाण्यमपि भवद्भिः स्वीकर्तुं न शक्यते।
यदि तेन तुल्यं प्रियाचितपति इत्यस्य प्रामाण्यं न स्वीक्रियते भवद्भिः तर्हि स्वीये दीप्सिता इत्यस्यापि प्रामाण्यं भवद्भिः न स्वीकर्तव्यम् इत्यपि आशयः स्याद् इति मन्ये। तत्रापि स्पृहात्याज्य अतएव अर्धतृतीयम् इति उक्तम्। दीप्सिता इत्यस्य प्रामाण्यं स्वीक्रियते भवद्भिः किन्तु तेन तुल्यं क्रियाचेदपति इत्यस्य प्रामाण्यं कथं न स्वीक्रियते भवद्भिः इत्यपि आशयः स्यात् यद्यपि आचार्य प्रबलैः सम्यक् अधि एते पाठितवन्तः तथा अवशिष्टाः जावन्तः अंशाः तान् सर्वान् अंशान् झटित्येव एते पाठितवन्तः तदर्थम् एतेषां चरणयोः नूनमेव वारं वारं प्रमाणान् आचार्य श्रीधर मिश्र महोदयानां चरणयोः प्रमाणाञ्जलिं विनिवेद्य तथा च विशेषतः अस्माकं राजधर मिश्र महोदयाः तान् प्रति अपि धन्यवादः स्यात् तथा च उमेश नेपाल महोदयाः अपि वर्तन्ते तान् अपि प्रणम्य अधिकं किं वक्तव्यं सङ्कल्पः मिश्रमहोदयानां यः सङ्कल्पः सः पूर्णो जातः आचार्य श्रीधर मिश्र महोदय कारणं भवन्तः एव प्रथमं सर्वप्रथमं भवता अहं विचार भवता सह एव कृतवान् नाम किन्तु भवन्तः विशेष अयोग्यः पुरुषो नास्ति योजकस्तत्र दुर्लभः तथापि अद्यापि भवद्भिः सम्पूर्णमपि धात्वर्थप्रकरणं पाठितवन्तः भवन्तः अतः भवतां कृते अपि विशेषतः धन्यवादः स्यात् तथा च ये शिष्याः छात्राः सन्ति ते छात्राः अपि अतीव योग्याः वर्तन्ते तथा काण्डं अश्विनी वर्तते नरेशः वर्तते पद्मा वर्तते प्रिया वर्तते एकञ्च दास महोदयाः सन्ति आचार्य अनन्त वर्तते आनन्द वर्तते अवशिष्टाः सन्ति तेषां नामोच्चारणं भवन्तः एव करिष्यन्ति दिनेश विष्णुः वर्तते सर्वे सन्ति विशेषतः तस्मिन् अवसरे आचार्य गणेश्वर नाथ झा महोदयं नूनमेव स्मरामः वयं यतोहि तेषां यत् पाण्डित्यं यत् च अध्यापनं तत् नूनमेव अस्माकं कृते ते अत्र आगत्य पाठितवन्तः इति अस्य कार्यक्रमस्य अस्ति विशिष्ट अनुभवः इति अहं मन्ये। अधिकं वाक्यं ब्रुवः अतः सर्वान् प्रणम्य ये च शिष्याः सन्ति तान् सर्वान् आशिषा विभूष्य अत्रैव प्रीणामि धन्यवादः। एका सूचना वर्तते अत्र अस्मिन् कार्यक्रमे सर्वेषां कृते ये भी यावन्तः अपि छात्राः आसन् अत्र प्रतिभागिनः आसन् सर्वेषां कृते तत्र प्रमाणपत्रमपि दास्यते अतः चिन्ता नास्ति परञ्च तत् प्रमाणपत्रं कदा दास्यते तदर्थमपि वारं वारं न किमपि वक्तव्यं यथासमयं झटित्येव तत् प्रमाणपत्रम् अस्माभिः प्रदास्यते इति सूचना। इदानीम् अस्माकं तावत् उमेश नेपालमहोदयाः एव आचार्यवर्यः एवं सर्वे सर्वस्यापि कार्यक्रमस्य एते एव प्रवर्तकाः सन्ति त एव धन्यवादविज्ञापनेन अस्य कार्यक्रमस्य समापनं करिष्यन्ति ततः अध्यक्षवर्याणाम् अद्य किं वा तत्र तेषाम् आशीर्वादः तु जातः एव अथापि मन्ये धन्यवादात् प्राग् ते आचार्याः अपि क्षणद्वयेन एकेन क्षणेन वा किमपि वक्तव्यम् अध्यक्ष आचार्य श्रीचरचरण आप आवाज आवाज हाँ लाल बटन सर्वान् विदुषः एकतन्त्रेण अविवाद्य योऽयं कार्यक्रमः संस्कृतविश्वविद्यालयेन आयोजितः अस्मिन् कार्यक्रमे अनेके विद्वांसः सम्प्राप्ताः यथा चिदानीं विश्वकान्तपाण्डे महोदयैः उक्तं यद् देशस्य ये प्रकाण्डाः विद्वांसः आसन् ते सर्वेपि विद्वांसः अत्र आचार्यत्वेन सम्प्राप्ताः आसन् इति अस्माभिः दृष्टा एव तत्र सम्पूर्णानन्दसंस्कृतविश्वविद्यालयतः डाक्टर् ब्रजभूषण ओझा महोदयः आगताः आसन् एवं केन्द्रीयसंस्कृतविश्वविद्यालयस्य अस्माकम् अगर्तलापरिसरस्य
गणेश्वर झा महोदय आगता, विश्वकांत पांडे महोदय आगता, विश्वविद्यालय से जगद्गुरु विश्वविद्यालय से कार्यक्रम से कुशल तत्र संचालक डॉक्टर राजधर मिश्र महोदय, किंच डॉक्टर उमेश नेपाल महोदय सदृशा महंत विद्वांस अत्र अस्मिन् कार्यक्रमे समवेता आसन इति कार्यक्रम से महतीं शोभां ते सर्वेपि अवर्धयन्त, नात्र संदेह। अनेन कार्यक्रमेण ये वयम् अध्यापकः तेपि कदाचित् यदि संदिहाना स्याम तदा ग्रंथान अवलोक्य अस्माकम् अपि संदेहः तत्र दूरं गच्छति। अतः नूनम् अस्माभिरपि अध्यापनीयः अध्येतव्यः, यतो हि यत् ह्यस्तने दिवसे अस्माभिः ज्ञायते तस्यैव पाठस्य पुनः अद्य पाठनं क्रियते चेत् तदा कश्चित् नूतनं ज्ञानम् उदेति, बाधि बाधि जायते तत्त्वबोध। प्रतिभाया अपि लक्षणम् अस्ति, क्षणे क्षणे यन्नवताम् उपैति तदेव रूपं रमणीयताया। अतः एतादृशः यदि कार्यक्रमः भवति तदा अस्माकम् आचार्याणामपि ज्ञानं प्रवर्धते एव, पुनः पुनः अभ्यासः जायते, एवम् अस्माकं ज्ञानस्य यः परमः लाभः अस्ति यत् अस्माकं ज्ञानम् अस्माकं ये छात्राः सन्ति सन्ततयः सन्ति तेषु छात्रेषु सन्ततिषु च तस् ज्ञानं गच्छेत् इति अस्माकं अग्रिमा या पीढ़ी आगच्छति तत्रापि एषा विद्या गच्छेत्, अस्माकं एषा विद्या प्रवर्धता। एतदर्थम् एतादृशः कार्यक्रमः नूनः भवेत्, ये वयम् आचार्याः ते सर्वेपि एतादृशेषु कार्यक्रमेषु भागं गृह्णीयुः, येन कार्यक्रमस्य स्तरोपि वर्धेत। वयं तत्र आचार्यत्वेन व्याख्यातृत्वेन समामन्त्रिता, एतदर्थम् अहं विश्वविद्यालयं धन्यवादेन सभाजयामि, अन्यानपि विद्वद्धोरेयान् अभिवाद्य स्वकीयं वाचम् अत्रैव विसृजामि। धन्यवादः। उमेश नेपाल महोदय समापनं कुर्वन्तु, सर्वं समाकल्य समाकलय इति शुभम् इति समापनद्योतकं तत्र शब्दद्वयं सर्वेभ्यः अत्र आगत्य अस्याः परिषदः शोभां समेधितवद्भ्यः छात्रेभ्यः छात्राभ्यः अनेकशः धन्यवादाः। राजधरमिश्रमहोदयान् अहम् अनुरुन्धे, कृपया एतादृशान् कार्यक्रमान् उत्तरोत्तरं अनुवर्तयेयुः इति, ततः तेषामेव पूतस्य तपसः इदं फलं यत् पूतस्य नै पुत्रस्य तदपि पर्यायवाची एव शब्दः अस्ति यतो हि तथा तु ज्ञानं मत्कृते नास्ति, स एव करोति अस्तु तथापि, परन्तु यद्यपि सः सगुणब्रह्मस्थानीयः भवन्तः निर्गुणब्रह्मस्थानीयाः, आत्मा वै जायते पुत्रः सोऽपि राजधरे एव, एवमेव एवमत्र प्रारम्भ दिवसादारभ्य अद्यावधि यानि व्याख्यानानि जातानि तानि वस्तुतः सङ्ग्राह्यानि इतः परं भूषणसार प्रवचन पुनरुक्तीकर्तुं समर्थानि। इतः परं कुत्रापि भारते भूषणसार पाठ्यक्रमः विश्वविद्यालयेषु न स्थापनीयः धात्वर्थप्रकरणम् उद्दिश्य, यतः सर्वेपि छात्राः यथा अत्र पाठं लब्धवन्तः तथा विश्वविद्यालयेषु न लप्स्यन्ते इति दृढीयान् विश्वासः। अतः ये ये छात्राः भूषणसारं श्रोतुम् इच्छन्ति ते सर्वे छात्राः अत्र आगत्यैव भूषणसारं श्रुत्वा कृतकृत्यताम् अनुभविष्यन्ति, अतः विश्वविद्यालयेषु भूषणसारपाठ्यक्रमः निरर्थकः एव भवेत्। इतः परम् अहं राजधरमिश्रमहोदयाय वारं वारं निवेदये, ते मञ्जूषायां विद्यमानं धात्वर्थविचारमपि
एवमेव बहूनां विदुषां वचोभिः विपुलीकुर्युः छात्राणां हृदयंगमानि तत्त्वानि कुर्युः ततश्च अत्र आगताः यावन्तः छात्राः आचार्य अनंत आरभ्य विष्णुकांत पांडे महोदयाः तेषां भवतां तत्र भूवादेव धातवः इत्यत्र भवद्भिः कृतस्य व्याख्यानस्य आसेतु शीताचलं प्रसिद्धिः नितरां प्रसरीसरीति भवद्भ्यः अनेके धन्यवादाः। इदानीं ते तावत् अस्माकं गणेश्वर झा महोदयाः अत्र अस्मत् समक्षं न सन्ति, ते वेङ्कटरमणवर्याः अपि न सन्ति। तयोरपि विदुषोः व्याख्यानम् अनितरसाधारणं, तत्तत् विद्वत् मात्रा साधारणम् अभूतां, तेभ्योपि विद्वत् ताभ्यामपि विद्वद्भ्याम् अनेकान् धन्यवादान् व्याहरामि। अन्ते सर्वस्यापि अस्य व्याख्यानस्य तत्र मणिरिव अन्ते आगत्य सर्वं सारं सङ्गृह्णन्तः आचार्याः श्रीधरमिश्रः अस्य धात्वर्थ्यप्रकरणस्य समाप्तिं कृतवन्तः, तेभ्यः बहवः धन्यवादाः। और राजधर जी, आपको तो कहना ही नहीं, आपने तो जबरदस्त अंत में सब समेट दिया, तो आपको वारं वारं प्रणाम करता हुआ धन्यवाद निवेदन करता हूँ। और अधिक अब क्या बोले, सब लोगों को बहुत परेशानी हो रही है, हम लोग एक एक करके छूट रहे हैं, तो सर्वेभ्यः धन्यवादान् वितीर्य, अहम् अपि विरमामि, धन्यवाद। बहुत बहुत, और बहुत वास्तव में अब हिंदी भाषा के द्वारा सभी भारतीय छात्रों को और विदेश से जो पधारे हुए थे, आप सबको तो कितना भी धन्यवाद दूं कम है, क्योंकि आप सबको ही लेकर के हम सभी अध्यापकों का अस्तित्व है। इसीलिए पुनः पुनः और बार बार आपका, आप सबको आशीर्वाद, धन्यवाद, आभार देता हुआ, और इस संपूर्ण कार्यक्रम की सफलता के लिए भवन्तः एव प्रमाणम्। अतः भवेभ्यः सर्वेभ्यः साधुवादं वितीर्य, अत्रैव उपसंहराम एवं च अनुरुन्धे आशासे यत् आगामी कार्यक्रमे पुनः एवमेव वयं सर्वे अत्र प्राप्स्यामः इति कृत्वा अहम् अत्रैव उपसंहराम कार्यक्रमं च समापयामि इति। धन्यवादः, नमो नमः। प्रणामः। षोडशसङ्ख्याकाः छात्राः अस्य साफल्यं प्रमाणयन्ति गुरुः। सत्यं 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 सत्यम्। अस्तु अस्तु, नमो नमः, स्वागतं। प्रणामः। धन्यवादः।